कालः अतीव शक्तिशाली अस्ति। महान् भूकम्पः भूतकालस्य भविष्यस्य च यात्रा जीवजातीनां विकासः एतत् ब्रह्माण्डम् इयं च पृथिवी मनुष्याय जीवनस्य महत्त्वपूर्ण विषयान् कथयन्ति। किं कर्तव्यं किं न कर्तव्यम् इति। कुत्र गन्तव्यं कुत्र न गन्तव्यम्। यतः कोऽपि मनुष्यः न इच्छति यत् तस्य दुष्कृतं भवतु। भवन्तः प्रातःतः सायं पर्यन्तं परिश्रमं कुर्वन्ति किमर्थम्? यतः भवन्तः इच्छन्ति यत् भवतः आगच्छन् दिवसः उत्तमः भवतु। भवतः भविष्यं भद्रं भवतु, प्रियजनाः सुखिनः भवन्तु, जीवने शुभदिनानि पश्यन्तु। जीवने भवतः वा भवतः प्रियजनस्य वा कस्यापि रोगस्य, व्याधिस्य, दारिद्र्यस्य इत्यादीनां समस्यानां सामना न कर्तव्यः। अतएव भवन्तः धर्मेषु विश्वासं कुर्वन्ति, शास्त्रेषु विश्वासं कुर्वन्ति अथवा महापुरुषेषु विश्वासं कुर्वन्ति, सुकृतेषु विश्वासं कुर्वन्ति, प्रार्थयन्ति येन जीवनस्य उद्देश्यं सफलं भवति। अतएव ज्ञातुम् अतीव महत्त्वपूर्ण यथा त्रुटियः न भवति। एतदर्थं मनुष्येण किं दोषं किं सम्यक् किं सत्यं किं मिथ्या इति ज्ञातव्यं भवति। कुत्र गन्तव्यः कुत्र न गन्तव्यः। यतः यदि सम्यक् मार्गम् अनुसृत्य तर्हि किमपि दुष्टं न भवितुम् अर्हति तथा च यदि अपराधमार्गम् अनुसृत्य तर्हि किमपि शुभं न भवितुम् अर्हति। साधु सर्वेषां मनसि भवति यत् अहं सम्यक् मार्गे गच्छामि। यदि वयं सम्यक् मार्गे गच्छामः तर्हि जीवने अनावश्यकं दुःखं किमर्थं स्यात्। दुःखस्य कारणद्वयं वर्तते यत् अस्य वचनस्य अन्ते व्याख्यास्यामि। अहं वदामि यत् पृथिव्यां बहवः भूकम्पाः भविष्यन्ति ततः अन्ते अतीव महत् भूकम्पः आगमिष्यति ततः पूर्वं सर्वेषां स्वमार्गः अन्वेष्टव्यः। एषः महान् भूकम्पः कथं भविष्यति मया मम अनेकेषु वीडियोषु पुस्तकेषु च सम्यक् व्याख्यातं, परन्तु तदपि यदि कोऽपि मम समीपम् आगत्य अन्तर्जालमाध्यमेन वा ज्ञातुम् इच्छति तर्हि अहं पाठयितुं शक्नोमि। अस्य महान् भूकम्पस्य विशेषः भविष्यति यत् सर्वे सज्जनाः सुरक्षिताः तिष्ठन्ति, दुष्टजनाः च नष्टाः भविष्यन्ति। शेषाः ये न शुभाः न दुष्टाः ते यत्र इदानीं सन्ति तत्रैव तिष्ठन्ति। एतस्यान्ते अपि वक्ष्यामि के ते सज्जनाः रक्षिताः भविष्यन्ति, के मध्यमाः जनाः तिष्ठन्ति, के च दुष्टाः जनाः सदा नश्यन्ति। भवद्भ्यः अपि वक्ष्यामि यत् मनुष्यस्य भाग्यं स्वहस्ते अस्ति वा ईश्वरस्य हस्ते अस्ति वा। प्रथमं ज्ञातव्यं यत् कति मार्गाः सन्ति, ते कुत्र सन्ति, कथं गन्तव्यम् इति। प्रथमः भागः कालमार्गेण भूत भविष्यत् काले यात्रा। अद्यत्वे अस्माकं पृथिवी तृतीयग्रहमार्गे अस्ति। पूर्वं चतुर्थग्रहमार्गे आसीत्, भविष्ये च द्वितीयग्रहमार्गे भविष्यति। तृतीयग्रहमार्गः अपि मानवलोकः मृत्युलोकः वा कथ्यते। मृत्युलोके एषा पृथिवी सूर्यं परितः सार्धसहस्रद्वयं क्रान्तिं सम्पन्नवती अस्ति। अस्य मर्त्यलोकस्य अनेकानि लक्षणानि सन्ति यथा न कश्चित् पुरुषः अत्र कालगुप्तमिदं जानाति यत् अहं कथयिष्यामि। अत्र भविष्ये किं भविष्यति इति कोऽपि न जानाति। यद्यपि केचन जनाः भविष्यद्वादित्वं वदन्ति तथापि एतत् सर्वं निर्दोषबालानां क्रीडा एव। तानि दावान् कुर्वन्तः एव न जानन्ति यत् श्वः तेषां किं भविष्यति। स एव एतत् रहस्यं वक्तुं शक्नोति यः भविष्यं गत्वा ततः प्रत्यागतवान्। एवम् अवगच्छन्तु, 20 हलभवने शतं जनाः रेखा निर्माय सोपानम् आरोहन्ति। तस्य भवनस्य प्रत्येकं तलस्य भिन्नाः आश्चर्यजनकाः रहस्याः सन्ति ये तान् तलानाम् आरोहणानन्तरम् एव द्रष्टुं शक्यन्ते। त्वं 20 तलम् आरुह्य पञ्चमतलस्य जनान् वक्तुम् इच्छसि यत् अधः तलयोः किं किं रहस्यं निगूढम् अस्ति। अथ भवन्तः स्वस्य 20 तलात् अवतीर्य पञ्चमतलं गन्तुं प्रवृत्ताः भविष्यन्ति। ततः भवन्तः तत्रत्याः जनान् वक्तुं शक्नुवन्ति यत् अग्रिमेषु तलेषु के रहस्याः निगूढाः सन्ति। परन्तु प्रश्नः अस्ति यत् एतावत् परिश्रमं कृत्वा भवन्तः 20 तलं प्राप्तवन्तः तर्हि पञ्चमतलं किमर्थम् अवतरन्ति स्म। तथापि गन्तुं सुलभम् अथ पतनं सुलभम्। अस्य कृते किमपि परिश्रमस्य आवश्यकता नास्ति। केवलम् उपरि आरोहणार्थं परिश्रमः कर्तव्यः भवति। तथापि अहं भवद्भ्यः वक्तुमिच्छामि यत् मा पतन्ति अर्थात् भ्रान्त्या अपि अतीतं मा गच्छन्तु इति।
एतत् अवगन्तु यथा भवन्तः 50 वर्षाणि पूर्वं कस्मैचित् वक्तुम् इच्छन्ति यत् सेल्फोनः किं, तर्हि तदर्थं भवन्तः 50 वर्षाणि यावत् कालान्तरे गन्तुं प्रवृत्ताः भविष्यन्ति। अथवा भवन्तः अवगच्छन्ति यत् यदि भवन्तः 9 वर्षपूर्वं मृतं प्रियजनं मिलितुम् इच्छन्ति तर्हि भवन्तः 10 वर्षेभ्यः परं गन्तुम् अर्हन्ति। तत्रैव च त्वं पुरुषं तत्र प्राप्स्यसि। भवन्तः तस्य सह कथं समय यापयन्ति स्म इति सर्वान् अनुभवान् पुनः पुनः वक्तुं शक्नुवन्ति। कालान्तरयात्रा अतीव सुलभं कार्यम् अस्ति। तत्प्रवक्ष्यामि मा भूत् प्रयोगोऽयं कुरु। तत्र 4 मार्गाः सन्ति। यस्मात् बहिः प्रथममार्गेण गच्छसि चेत् वृक्षस्य वर्धमानं न द्रक्ष्यसि। अपि तु वर्धितः बृहत् वृक्षः लघुः भूत्वा अन्ते बीजरूपेण परिणमन् अन्तर्धानं च दृश्यते। शिल्पिनः बहुमहलभवनं स्थापयन्तः न दृश्यन्ते किन्तु बहुमहलभवनात् इष्टकाः पुनः गृहीत्वा भवनस्य आधारं प्राप्नुयुः इति दृश्यन्ते। रेल्यानानि अग्रे गच्छन्तः न दृश्यन्ते किन्तु पश्चात् विपर्यमाणाः दृश्यन्ते। भवन्तः पुनः स्वस्य वृद्धान् मृतान् जीवितान् द्रष्टुं शक्नुवन्ति तथा च यदा भवन्तः अधिकं पश्चात् गमिष्यन्ति तदा भवन्तः तान् वृद्धात् युवाभ्यः बालकेभ्यः परिवर्तमानाः द्रक्ष्यन्ति। लाल भारतीयाना नरसंहारस्य, औरंगजेबस्य हिन्दुना नरसंहारस्य, हिन्दुकन्याः अपहरणस्य, बलात्कारस्य, हत्यायाः च भयानकदृश्यानि अपि भवन्तः द्रक्ष्यन्ति, ये दृष्ट्वा भवन्तः त्रस्ताः भविष्यन्ति। यदि भवन्तः अधिकं पश्चात् गच्छन्ति तर्हि भवन्तः स्पष्टतया पश्यन्ति यत् ये जनाः एतान् ग्रन्थान् लिखितवन्तः ते किमपि न जानन्ति स्म। यद्यपि सः हृदयेन सद्भावेन ईश्वरे बहु विश्वासं करोति स्म, परन्तु आधुनिकज्ञानविज्ञानिनः तथापि सः अस्माकं पुरतः वानरः एव आसीत्। भवतः अतीतं गमनस्य अन्यः दोषः भविष्यति, अर्थात् 9 वर्षपूर्वं मृतं मित्रं मिलितु 10 वर्षेभ्यः परं गत्वा एव भवतः वयः अपि 10 वर्षेण न्यूनी भवति। यथा अद्यत्वे 40 वर्षाणि यावत् वयसि 10 वर्षपूर्वं गच्छसि चेत् 30 वर्षाणि भविष्यसि। इदानीं भवता गतषु वर्षेषु ये कष्टाः दृष्टाः ते सर्वे पुनः भवतः जीवने आगमिष्यन्ति तथा च सम्भवति यत् तस्य उपरि केचन अधिकाः क्लेशाः योजिताः भविष्यन्ति यतो हि अतीतेषु गमन प्रकृतेः संविधाने अपराधः एव। तानि सर्वाणि क्लेशानि भवता भोक्तव्यानि भविष्यन्ति। अथ भवता तेभ्यः 10 वर्षेभ्यः क्लेशेभ्यः किं शिक्षितव्यम् आसीत् इति ज्ञातम्, अधुना पुनः किमर्थं तानि एव कष्टानि गन्तुम् इच्छसि। यदि त्वम् अद्यापि गन्तुम् इच्छसि तर्हि अहं भवन्तं सूचयिष्यामि। भवन्तः स्वस्य वर्तमानजीवनस्य पूर्वघटनानि स्मर्तुं शक्नुवन्ति परन्तु अहं भवतः पूर्वजीवनस्य घटनाः द्रष्टुं शक्नुवन् इति विज्ञानं वदामि। एवं अवगच्छन्तु यत् यदि भवन्तः चलचित्रं यावत् अधिकं रिवाइण्डं कुर्वन्ति तर्हि भवन्तः पर्दापृष्ठस्य दृश्यं अधिकं द्रष्टुं शक्नुवन्ति, परन्तु भवन्तः तत् चलचित्रं तावत् एव रिवाइण्ड् कर्तुं शक्नुवन्ति यावत् तत् चलच्चित्रं भविष्यति। तथैव भवन्तः अस्य जीवनस्य घटनाः तावत् पूर्वं स्मर्तुं शक्नुवन्ति यदा भवतः मनसि घटनानां स्मरणशक्तिः प्राप्ता आसीत्। 5 वर्षस्य 3 वर्षस्य वा घटनामपि स्मर्तुं शक्नुत इति तात्पर्यम्। ततः पूर्वं भवतः मातुः गर्भे भवतः किं जातं, तस्मिन् गर्भे आगमनात् पूर्वं भवतः किं जातम् इति न स्मर्यते। भवन्तः अपि मन्यन्ते यत् भवतः जन्मदिने अयं संसारः न आरब्धः, अतएव भवतः जन्मपूर्वं यत् भवतः तदानीं कुत्र आसीत् तत् भवतः कृते रहस्यं, तस्मात् पूर्वं लोके यत् घटितं तत् अपि रहस्यं, तदेव भवन्तं वदामि। धर्मग्रन्थानां माध्यमेन सर्वे तान् अन्वेषयन्ति स्म किन्तु तस्मिन् कोऽपि सफलः नासीत्। तत्पि कारणम् अस्ति, अतएव प्रथमं तत् कारणम् अवगन्तु यथा भवन्तः एकाग्रतां कृत्वा एतत् सत्यम् अवगन्तुं शक्नुवन्ति। भाग 2 ग्रन्थानां माध्यमेन भूतस्य भविष्यस्य च अन्वेषणम्। ग्रन्थानां माध्यमेन ये भविष्यं ईश्वरं च अन्वेषयन्ति तेषाम् एतेषु ग्रन्थेषु अचलः विश्वासः अस्ति। खैर सत्यं तु एतत् यत् सर्वेषां जनानां ईश्वरस्य विषये विश्वासः अस्ति, परन्तु जनाः एतान् ग्रन्थान् ईश्वरस्य मार्गदर्शकान् इति भ्रान्त्या मन्यन्ते।
अद्यापि सर्वेषां धर्माणां जनानां एतेषु ग्रन्थेषु एतादृशः दृढः विश्वासः अस्ति यत् यदि तेषु लिखितं यत् 40तमे जन्मदिवसस्य प्रातःकाले यदि कश्चित् 7 निमेषेभ्यः परं नासिका निपीड्य म्रियते तर्हि सः मोक्षं प्राप्नोति तर्हि केचन जनाः तस्मिन् दिने एतत् प्रयोगं कुर्वन्ति आत्महत्या अपि करिष्यन्ति। विश्वव्यापार केन्द्रस्य घटना अपि पुस्तके अविचल विश्वासस्य परिणामः आसीत्। धर्मनाम्ना विद्याः वधाः च सन्ति, ये सर्वे एतेषु शास्त्रेषु प्रत्ययस्य परिणामाः सन्ति। संशोधकाः मन्यन्ते यत् एते ग्रन्थाः ईश्वरवत् शक्तिशालिनः सन्ति, ते सत्याः सन्ति, अतएव तेषु भूतकालस्य भविष्यस्य च सर्वे रहस्याः निगूढाः सन्ति। किन्तु एते ग्रन्थाः तावत् स्पष्टाः न सन्ति यत् तेषु सर्वम् अवगन्तुं शक्यते। किमर्थम्? अस्य कारणं ज्ञातुं सर्वप्रथमम् अस्माभिः अवगन्तव्यं यत् एते ग्रन्थाः केन लिखिताः, कदा लिखिताः, कथं लिखिताः, लेखकस्य च कियत् सत्यस्य ज्ञानम् आसीत्। उत्तरम् अपि अतीव सुलभम् अस्ति। प्रथमं ज्ञातव्यं यत् मनुष्यः कदा वस्तुतः लेखनं शिक्षितवान्। ततः भवन्तः पश्यन्ति यत् कलमकागजयोः आविष्कारः कतिपयवर्षाणि पूर्वम् अभवत्। ततः पूर्वं पत्रेषु, वृक्षाणां वल्कलेषु वा ततः पूर्वमपि शिलासु उत्कीर्णं कुर्वन्ति स्म। अथ यदा मनुष्यः लेखनं शिक्षितवान् स्यात् तदा तस्य लेखनस्य सम्यक् साधनं स्यात् तदा एतानि पुस्तकानि एव लिखितानि स्यात् इति सामान्यज्ञानम् अस्ति, यत् प्रथमशतके सम्भवन् नासीत्। सम्भवति यत् द्वितीयचतुर्थशताब्दपर्यन्तं जनाः संसाधनसङ्ग्रहे कर्तुं शक्नुवन्ति स्म। अधुना अत्र पश्यतु यत् तृतीयचतुर्थशताब्द्यां लेखनसाधनसङ्ग्रहः अभवत्, परन्तु तस्य लेखकस्य कियत् ज्ञानम् आसीत्। किं सः बैटरी सञ्चालितकाराणां विषये जानाति स्म? न हि। उपग्रहस्य, विमानस्य, व्यजनस्य, विद्युत्बल्बस्य, सङ्गणकस्य, दूरदर्शनस्य, बहुमहलभवनस्य वा रेल्यानस्य वा विषये तस्य ज्ञानम् आसीत् वा? नातीव। किं सः जानाति यत् पृथिवी वृत्ता अस्ति, कि तस्य अक्षे परिभ्रमणं सूर्यं परिभ्रमणं च ज्ञानम् आसीत्? न हि। अतएव तेषां शास्त्रेषु एतेषां विषये किमपि न लिखितम् इति अपि प्रमाणम् अस्ति। तथा च लिखितेपि दोषः। पृथिवी स्थिरा इति अपि अनेकग्रन्थेषु लिखितम् अस्ति, यत् अद्यतनकाले सर्वथा दोषपूर्णं सिद्धम् अभवत्। एतेषां विषये तस्य किमपि ज्ञानं नासीत् इति भावः। येषु विषयेषु तस्य ज्ञानम् आसीत् तेषु एव सः लिखितवान्। यथा वायुजलन्दी पर्वतमेघ पृथिवी आकाशचन्द्र सूर्यतारकादीनां विषयेषु के अल्पं ज्ञानम् आसीत्, तत् लिखितं शेषं विषयं रोचकं कर्तुं नाम्ना शिरहीन कल्पनाः प्रयुक्ताः ऑफ गॉड। ते पर्वतान् योजयित्वा स्वधर्म सम्प्रदायं वा मार्गं वा स्थापयित्वा गतवन्तः। इदानीं रोचकं वस्तु अस्ति यत् ते ग्रन्थाः शतशः वर्षपूर्वं सर्वत्र स्वीकृताः अभवन्। तेषु दिनेषु मनुष्यस्य मनः अपि लघुः आसीत्, अथ तानि शिरहीनानि वस्तूनि कस्यचित् स्वीकार्याः न प्रतीयन्ते स्म, मौनेन च स्वीकृताः आसन्। ते तेषां दत्तानां नियमानाम् अनुसरणं कर्तुम् आरब्धवन्तः यत् कदाचित् ईश्वरः एतेन प्रसन्नः भविष्यति। तथा च यदि कोऽपि क्लेशः आगन्तुं प्रवृत्तः अस्ति चेदपि तत् निवृत्तः भविष्यति। अतएव अस्य जगतः व्यवस्था ज्ञातुम् आवश्यकता वर्तते यत् भूतभविष्ययोः मार्गयोः मार्गदर्शनं कथं करणीयम् इति ज्ञातुं शक्यते। सर्वेषु धर्मसंस्थापकेषु कश्चन अपि भविष्यतः न आगतः। केवलं पूर्णविकसितः आत्मा भविष्यतः आगच्छति, यः अवतारः अपि उच्यते। एतत् सर्वं तेन मे कथितं यत् अहं भवद्भ्यः कथयामि। अवतारः कञ्चन धर्मं न स्थापयति, किन्तु एतानि सर्वाणि सत्यानि। अतएव सत्यसनातन इत्यपि कथ्यते। अथ एते सर्वे धर्म प्रतिष्ठिताः जनाः पुरा एव आसन्। अतएव भवन्तः पश्यन्ति यत् हिन्दू ईसाई यहूदी मुस्लिम बौद्ध जैनादीनां धर्माणां प्रचारकाः स्वधर्मस्य वा सम्प्रदायस्य वा स्थापना कृत्वा यस्य व्यक्तिस्य युगं परिधाय अनुयायिभ्यः तथाकथितानि बहुमूल्यानि वस्तूनि कथयन्ति तत् पुरातनं युगम्। न तत्कालस्य इति भावः। तस्य देशस्य तस्य वा वस्त्रं धारयित्वा भवन्तः किञ्चित् विशेषं ज्ञानं प्राप्नुवन्ति यत् अन्यः कोऽपि न जानाति, येन भवन्तः स्वर्गं गन्तुं शक्नुवन्ति। न हि।
तथा च सत्यमेव यत् तेषां सम्प्रदायानां संस्थापकाः न पृथिव्याः परिभ्रमणस्य विषये जानन्ति स्म, न च पृथिव्याः गोलत्वस्य विषये, न च सूर्यस्य पृथिव्याः च अन्तरस्य विषये, ये च तत्र पृथिवीमातुः केन्द्रे विश्वासं कुर्वन्ति स्म, न ईश्वरस्य चर्चा आसीत्, न च अस्मिन् पृथिव्याः स्वर्गगमनस्य। यदि ते पृथिवी कुतः आगता इति अपि न जानन्ति स्म तर्हि भविष्ये पृथिवीमातुः योजना का अस्ति, एषा पृथिवी कुत्र गन्तुं गच्छति, तस्मिन् समये मनुष्याः किं कर्तव्यम् इति कथं वक्तुं शक्नुवन्ति स्म। अस्मात् भवन्तः अनुमानं कर्तुं शक्नुवन्ति यत् एतेषां पुस्तकानां कारणात् अद्यत्न जगत् कियत् अन्धकारे नष्टम् अस्ति। प्रचारकाः अपि सहस्रवर्षपुराणानि वस्त्राणि धारयन्ति, हस्तेषु सेल्फोनं गृहीत्वा यूट्यूबे वीडियो पश्यन्ति, कारैः च परिभ्रमन्ति। एते जनाः आधुनिकजगति निवसन्ति, विश्वे च सहस्रवर्षपुराणाः नियमाः उपदिष्टाः सन्ति। अज्ञानस्य सीमा नास्ति, मूर्खतायाः सीमा नास्ति, तस्य उपरि वयं सम्यक् इति दम्भस्य सीमा नास्ति। जगत् भ्रष्टं, तथापि एतान् ग्रन्थान् स्वमार्गदर्शकान् मन्यते, अतएव एतत् ज्ञानं उपलब्धं भवति चेदपि बहुशकं यावत् कोऽपि मयि विश्वासं कर्तुं न शक्तवान्। कालमार्गस्य तस्मिन् स्तरे एतानि पुस्तकानि लिखिताना सद्भावमपि पश्यन्तु। तस्य ईश्वरस्य प्रति अचलः विश्वासः, स्वर्गे विश्वासः, नरकस्य विषये विश्वासः, सम्यक् मार्गे अशुभमार्गे च विश्वासः, आत्मायां विश्वासः, मोक्षे विश्वासः आसीत्, यत् केचन स्वर्गं वदन्ति स्म, केचन मोक्षं च आहूतवन्तः। सः ईश्वरस्य विषये अतीव उत्तमवस्तूनि लिखितवान्। दयालुः दयालुः, सर्वव्यापी सर्वज्ञः सर्वज्ञः, कर्ता कर्ता, सहायकः सौभाग्यदाता, इष्टप्रिणामदाता, इच्छापूरकः, सर्वस्य पिता सर्वस्य प्रदाता, मोक्षदाता, हरकः इत्यादिभिः भावैः ईश्वर प्रेम दर्शितवान्, भयं शोकप्रदं सुखप्रदं इत्यादि। यद्यपि अस्मिन् दीर्घे कोटिद्वमाइल मार्गे ईश्वरः सर्वत्र स्तुतः, तथापि ईश्वरः सर्वेषां कृते रहस्यं जिज्ञासाविषयं च तिष्ठति। तत्कालस्य लेखकानां सर्वोत्तमम् आसीत् यत् तेषां ज्ञातं वा पूर्णविश्वासः वा आसीत् यत् स्वर्गलोकात् अतीव सत्पुरुषः पृथिव्यां आगच्छति, यः सज्जनानां रक्षणं करोति, दुष्टजनानां नाशं च करोति। अधुना अत्र रहस्यं यत् कथं ते जानन्ति यत् एषा आत्मा स्वर्गलोकात् पृथिव्यां आगच्छति इति। उत्तरं, वस्तुतः एते पूर्वपृथिव्याः जनाः आसन् ये अस्य घटनायाः समये तत्र उपस्थिताः आसन्। 12 कक्षायाः असफलाः छात्राः यथा 11तः 12 पर्यन्तम् आगच्छन्तीनां नूतनानां छात्राणां मध्ये एकवर्षं यावत् तिष्ठन्ति, तदा ते असफलाः जनाः अन्तिमपरीक्षायाः समये किं घटितम् इति स्मर्यन्ते। अथ आदौ ये तेषु ग्रन्थेषु अवतारविषये लिखितवन्तः ते एव पूर्वपृथिव्याः जनाः आसन् ये पुराकालमार्गे अवशिष्टाः आसन्। सः एतानि सर्वाणि घटनानि पूर्वपृथिव्याः एकविंशतिशतके दृष्टवान् स्यात्। किञ्चित् त्रुटिकारणात् ते कालान्तरे अग्रे गन्तुं न शक्तवन्तः, सङ्गणकयुगात् पाषाणयुगं यावत् सीधा पतित्वा पूर्वं स्थितवन्तः। विंशतितलात् पतित्वा सः सीधा प्रथमतलम् आगतः, यत्र सः गतरात्रौ स्वप्नवत् किञ्चित् स्मरति स्म, परन्तु लेखनसुविधायाः अभावात् सः किमपि लिखितुं न शक्तवान्। यदा च सः साधनानि सङ्ग्रहे कर्तुं समर्थः अभवत्, लिखितुं सः पुरातनस्वप्नः इव एतत् घटना विस्मृतवान्। यद्यपि ते नवभूमौ शिलासु उत्कीर्णानि कानिचन पुस्तकानि, अनेकानि चिह्नानि च प्राप्नुवन्, तथापि ते तत् न अवगच्छन्। एतानि पुस्तकानि चिह्नानि च के अत्र आन्विष्यन्ति स्म, कदा कुतः कथं च, तदा तेषां मनसि यत् पूर्वं यत् किमपि घटितं तत् अस्मिन् पृथिव्यां अस्मिन् कक्षायां एव घटितम् इति। किञ्चित् कालानन्तरं तानि पुस्तकानि अपि रजसि मिश्रितानि अभवन्, केचन चिह्नानि मानवजातेः कृते सदा रहस्यरूपेण एव अभवन्। लेखकाः तस्मिन् एव पाषाणेषु उत्कीर्णानां प्रतीकानाम् आधारेण लेखनं आरब्धवन्तः। तदनन्तरं लेखकाः यत् किमपि मनसि आगच्छति स्म तत् असङ्ख्यकाः लिखन्ति स्म। पठित्वा आगच्छन्तः जनाः च तस्मिन् विश्वासं कुर्वन्तः एव आसन्। तदा तस्य लेखनी कदापि न स्थगितवती। अद्य तस्य सहस्राणि वीडियोः प्रतिदिनं यूट्यूबे अपलोड् भवन्ति। एवं प्रकारेण पाषाणयुगात् यूट्यूब युग पर्यन्तं कोटिकोटिमाइल पर्यन्तं यात्रा अतीव आश्चर्यजनकः, रोमांचकारी, आनन्ददायकः, दुःखदः
कष्टप्रदः च अस्ति। विंशतित्लात् पतित्वा ये अत्र स्थिताः तेषां प्राणाः बहवः विषयाः जानन्ति ये समय प्रकाशिताः भविष्यन्ति। यथा यस्मिन् दिने सर्वे जनाः पञ्चमतलं प्राप्नुवन्ति पठित्वा आगच्छन्तः जनाः च तस्मिन् विश्वासं कुर्वन्तः एव आसन्। तदा तस्य लेखनी कदापि न स्थगितवती। अद्य तस्य सहस्राणि भिडियाः प्रतिदिनं यूट्यूबे अपलोड भवन्ति। एवं प्रकारेण पाषाणयुगात् यूट्यूब युग पर्यन्तं कोटिकोटिमाइल पर्यन्तं यात्रा अतीव आश्चर्यजनकः, रोमांचकारी, आनन्ददायकः, दुःखदः, कष्टप्रदः च अस्ति। विंशतित्लात् पतित्वा ये अत्र स्थिताः तेषां प्राणाः बहवः विषयाः जानन्ति ये समय प्रकाशिताः भविष्यन्ति। यथा यस्मिन् दिने सर्वे जनाः पञ्चमतलं प्राप्नुवन्ति। एते जनाः राजनीतिः, विधि, न्यायव्यवस्था, शासनव्यवस्था, व्यापार विज्ञानं च इति क्षेत्रेषु अग्रे सन्ति। तथा च अधिकांशः जनाः अपारं धनं सञ्चयन्ति। यदा भवन्तः अरबति पश्यन्ति तदा भवतः मनसि प्रश्नः आगच्छति यत् एतावत् परिश्रमं कृत्वा अपि वयं दरिद्राः स्मः, सः कथं अरबतीयः अभवत्? पूर्वजन्म कर्म इत्यपि वदामः। यदि भवान् निकोला टेस्ला इत्यस्य विषये जानाति तर्हि भवतः मनसि एकः प्रश्नः आगतः स्यात् यत् निकोला टेस्ला इत्यनेन विद्युत् कथं आविष्कृतम्? कथं तस्य मनः एतावत् भिन्नम् आसीत्? अन्ये जनाः तत् कार्यं किमर्थं कर्तुं न शक्तवन्तः? उत्तर: यतः निकोला टेस्ला इत्यस्य तत् ज्ञानं पूर्वपृथिव्याः अष्टादशशतके आसीत्। यथा मया भवद्भ्यः उक्तम्, अस्य मार्गस्य एकः विशेषः अस्ति यत् अत्र कोऽपि व्यक्तिः भविष्यस्य विषये न जानाति, अस्य शरीरस्य पूर्वं कुत्र आसीत् इति अपि न जानाति। शङ्कराचार्यसदृशः महात्मा भवेत्, एलोन मस्कसदृशः व्यापारी, नरेन्द्र मोदी सदृशः सुशासकः, निकोला टेस्ला इव वैज्ञानिकः वा न कश्चित् जानाति। एक एव एतत् रहस्यं जानाति, यः प्रकृतेः नियमानुसारं भविष्यं देवलोक गतः, एकदा तत्र स्थित्वा सर्वज्ञः भूत्वा ततः पुनः आगतः, अर्थात् अस्मिन् पृथिवीमार्गे। तदा तस्य शरीरं मानवलोकस्य मार्गस्य भविष्यति, परन्तु तस्य मनः पूर्णतया विकसितस्य भविष्यस्य मार्गस्य भविष्यति। परन्तु प्रश्नः अस्ति यत् ततः कश्चन व्यक्तिः अत्र किमर्थम् आगमिष्यति स्म? यदि अहं वदामि यत् भवन्तः स्वकारणं सङ्गणकं, वातानुकूलनं, प्रासादम्, उद्यानं च त्यक्त्वा 65 वर्षेभ्यः पृष्ठतः जगति गमिष्यन्ति, अथ तत्रैव कठिनजीवनं स्मर्यन्ते एव भवन्तः कम्पिताः भविष्यन्ति, न बाबा न इति वदिष्यन्ति। परन्तु यदि भवान् यथार्थतया दयालुः दानशीलः च अस्ति तथा च भवान् अस्य जगतः सेवायै किमपि विशेषं दानं गन्तुम् अर्हति तर्हि भवान् ता दुःखं स्वीकुर्वितुं शक्नोति। तथा च पूर्णविकसितात्मनाग्रहात् महात्मनः अत्र आगत्य अत्र अज्ञानिनः जनान् भूत भविष्यस्य रहस्यं पाठयितुं साहसं सङ्ग्रहीतुम् अर्हति। यतः अत्रत्याः जनाः न केवलम् अज्ञानिनः अपितु हठिनः, कट्टरपन्थी, अधर्मी, अशिष्टाः, भयानकाः च सन्ति। तदनन्तरम् अत्र आगत्य एव तस्य स्वर्गशरीरं म्रियते, स आत्मा मनुष्यशरीरे जन्म प्राप्स्यति। मनुष्यः शरीरे जन्म प्राप्नोति एव सः क्षुधा अनुभविष्यति, तस्य धारणार्थं वस्त्रस्य आवश्यकता भविष्यति, तस्य निवासार्थं गृहस्य आवश्यकता भविष्यति, तस्य पाकशालायाः अपि आवश्यकता भविष्यति, तस्य स्नानगृहस्य अपि आवश्यकता भविष्यति, अर्थात् तस्य सर्वाणि मूलभूतावश्यकतानि आवश्यकानि भविष्यन्ति। येषा आवश्यकता सामान्यस्य व्यक्तिस्य भवति। सः अतीव ज्ञानी भविष्यति, परन्तु तस्य वचनं कोऽपि न श्रोष्यति, न कश्चित् श्रोष्यति, यतः भविष्ये पृथिव्याः गर्भात् चन्द्रस्य जन्मनः पृथिव्याः स्वर्गगमनस्य च घटना केनापि न दृष्टा, न च केनापि लिखिता, तस्य विषये न च पठितवान्। शास्त्रेषु क्वचित् लिखितं चेदपि न स्पष्टम्। अतएव तस्य सर्वं वचनं निष्प्रयोजनं मन्तव्यं भविष्यति। यद्यपि अतीतानां विषये कोऽपि अपि न जानाति, परन्तु जनसमूहः शास्त्राणि कण्ठस्थं कृत्वा प्रचारं कुर्वन्तं मन्यते यत् कदाचित् ते सत्यं वदन्ति स्यात् इति। यतो शास्त्रेषु लिखितानि वस्तूनि वदति। निकोला टेस्ला भविष्यं न गतः, किन्तु वर्तमान मानवजगति विद्युत् कथं उत्पद्यते इति तस्य सम्पूर्णं ज्ञानम् आसीत्।
यस्य प्रकटीकरणाय कतिपयवर्षेभ्यः समयः अभवत् किन्तु तस्य अन्तः आत्मा जानाति स्म यत् एतत् न केवलं सम्भवं भविष्यति अपितु निश्चितं अपि भविष्यति। यथा अहं जानामि यत् एकस्मिन् दिने वा अन्यस्मिन् दिने वा एतत् त्रयाणां कालखण्डानां ज्ञानं जनानां मनसि अवश्यमेव उपविशति अर्थात् किमर्थम् अहमपि दशकैः चिन्तयन् अस्मि यतोहि सत्यम् एकस्मिन् दिने वा आगन्तुं भवति। यदि एलोन मस्कः भविष्ये वर्तमान कालात् किञ्चित् दूरं गत्वा पृथिव्याः गर्भात् चन्द्रस्य जन्म दृष्ट्वा मिथ्यासत्यमार्गस्य भित्तिं लङ्घ्य भविष्ये किञ्चित् दूरं गत्वा प्रत्यागतवान् स्यात् स्मृतिं सुदृढं कृत्वा तदा सः युगं परिवर्तयिष्यति स्म। किन्तु भित्तितः परं गन्तुं न शक्तवान् अत एव चन्द्रस्य उत्पत्तिं न जानाति। एतेषु त्रिषु लोकेषु यात्रागुह्यं यो मे कथितं भवद्विधः सामान्यः परन्तु अतीव सत्प्रातः अस्ति तस्य सदृशः अन्यः कोऽपि अस्मिन् पृथिव्यां नास्ति। अस्मिन् पृथिव्यां एकः एव आत्मा अस्ति यः प्रकृतेः नियमम् अनुसृत्य भविष्यतः आगतः। अन्ये सर्वे प्रतिभाशालिनः अतिबुद्धिमानाः जनाः प्रकृतेः नियमं तिरस्कृत्य स्वमात्र पृथिव्यां द्रोहं कृत्वा अस्मिन् जगति आगताः आथते जीवन्ति पुरातनकाले ते स्वधर्ममात्रम् अनुसरन्ति। भवन्तः ये जनाः पुरातनधर्मवेषधारिणः परिभ्रमन्तः पश्यन्ति ये स्वयमेव कट्टरपन्थी इति वदन्ति तेषु अधिकांशः जनाः एव जनाः सन्ति। तेषां नेत्राणि तदा न उद्घाटितानि अधुना अपि न उद्घाटितानि सन्ति। तदा ते कट्टरपन्थिनः आसन् अधुना अपि कट्टरपन्थिनः सन्ति। तदा तेषां विश्वासः यत् धार्मिकं शास्त्रं तत् एव ग्रन्थम् अधुना अपि तेषां विश्वासः अस्ति। पृथिवीमात्रं वञ्चयन्तः अत्र आगताः अतएव एतां पृथिवीमातुः अपि अन्नजलं खादित्वा द्रोहं कर्तुं शक्नुवन्ति। अस्याः मातुः भोजनं खादित्वा अपि सः तस्याः बालकानां प्रति स्नेहः कदापि न अनुभूयते। एतत् यथा भारते निवसन्तः अन्यधर्मस्य कति जनाः भारतीयभोजनं खादित्वा अपि भारतमात्रं स्वदेशं न मन्यन्ते। एते वञ्चकाः अनैष्ठिकाः सन्ति। नोएडानगरे मम गृहात् कतिपयेषु गजदूरे एव एकं चिकित्सालयम् आसीत्। पश्चात् अहं ज्ञातवान् यत् तत्रत्याः केचन वैद्याः रोगिणः संज्ञाहरणं कुर्वन्ति स्म तेषां वृक्कं च निष्कासयन्ति स्म। एतादृशानि उदाहरणानि सहस्राणि सन्ति। किम् अस्याः मातुः कोऽपि बालकः तादृशं कार्यं करिष्यति? ये तादृशं कुर्वन्तः मनुष्याः भवेयुः। तेषां शरीरं मनुष्यस्य एव किन्तु पूर्वतः अद्यपर्यन्तं प्रकृतिवञ्चकाः जनाः सन्ति। एते परग्रहीयाः सन्ति। एते जनाः प्रकृतिं वञ्चयित्वा कालेन सह न चलित्वा अस्मिन् दुःखे जायन्ते अतएव ते सामान्यजनानाम् अपेक्षया किञ्चित् वृद्धाः भवन्ति। एते मौलवी पास्टर साधु महात्मा इत्येतयोः वेषे अपि च व्यापारी राजनेता वकीलः न्यायाधीशः वैज्ञानिकः च वेषे सन्ति। अतएव मात्रं वञ्चयित्वा कालान्तरं न गन्तव्यम्। परन्तु यथा मया पूर्वम् उक्तम् अत्र रहस्यतमं वस्तु अस्ति यत् भविष्ये तस्य किं भविष्यति इति कोऽपि मानवः न जानाति। अस्मिन् शरीरे आगमनात् पूर्वं च किं जातम्। शताब्दस्य इतिहासे यः पुरुषः उत्तमः कार्यं कृतवान् सः अपि एतयोः विषयोः न जानाति। अतएव दुष्टात्मना जनाः अस्य रहस्यस्य लाभं लभन्ते सज्जनाः सत्कार्यं कुर्वन्तः एव तिष्ठन्ति। अधुना महत् प्रश्नः अस्ति यत् यदि एतानि रहस्यानि कोऽपि न जानाति तर्हि सत्यम् असत्यं च कथं ज्ञास्यति। तदा यदि कश्चित् कथयति यत् अहं परमेश्वरः अस्मि अहं स्वर्गात् आगतः अस्मि तर्हि अन्ये सर्वे तस्य विश्वासं करिष्यन्ति। अथवा कोऽपि मनुष्यः स्वं त्रिकालदर्शी ईश्वरस्य समीपस्थं वा मोक्षदाता वा इति घोषयितुं शक्नोति। अथ उत्तरम् अस्ति यत् आम् शक्नोति तत् कृतवान् करिष्यति च अन्ये सर्वेपि तस्मिन् विश्वासं कृतवन्तः कुर्वन्ति करिष्यन्ति च। एते अतीव वृद्धाः अन्यस्य पृथिव्याः जनाः यद्यपि तेषां शरीरम् अस्याः पृथिव्याः रजः निर्मितः अस्ति किन्तु ते अन्यस्य पृथिव्याः जनाः सन्ति। यदि ते धर्मक्षेत्रे सन्ति तर्हि ते मायाप्रसारणे निपुणाः सन्ति यतः तेषां वाक्पटुता अस्ति। ते प्रेक्षकाणां मनः जानन्ति अनुयायिना च समूहः सङ्गृह्य राजजीवनं यापयतु। एते जनाः प्रत्येकस्मिन् धर्मे प्रत्येकं प्रान्ते सन्ति।
तेषु केचन स्व ईश्वरं वदन्ति केचन च ईश्वरस्य मार्गं दर्शयन्ति तथा च ते अपारं धन सञ्चयं कर्तुं तस्य उपभोगं कर्तुं च जानन्ति। अस्मिन् मार्गे एतत् अवश्यमेव भवति। भाग 3 कालमार्गे अस्माकं पृथिव्याः इतिहासः युगचक्रण च भवन्तः अस्याः पृथिव्याः अतीतानां विषये बहवः विषयाः जानन्ति यतो हि इतिहासरूपेण बहवः विषयाः लिखिताः सन्ति। यद्यपि धनजनानां दबावेन लेखकाः इतिहासं विकृतवन्तः परन्तु पाषाणयुगः, लौहयुगः, ताम्रयुगः, मुगलकालः, अमेरिकायाः आविष्कारः, लालभारतीयानां विनाशः, मुगलानां आतङ्कः, भक्तिकालस्य घटनाः इत्यादयः बहवः विषयाः सत्याः सन्ति वर्तमानयुगं प्रति। अथवा एतादृशेषु दीर्घविवरणेषु गन्तुम् आवश्यकता नास्ति। भवन्तः प्रायः स्मर्यन्ते यत् मासपूर्वं वर्षपूर्वं वा भवतः किं घटितम् अथवा जन्मतः एव भवतः जीवन कथं गतम्। परन्तु यत् भवन्तः न जानन्ति तत् भविष्यम् एव। भविष्यं तव स्वभविष्यं संसारस्य भविष्यं वा भवेत्। भविष्यं ज्ञातुं प्रकृतेः नियमानाम् अनुसरणं कर्तव्यम्, परन्तु अतीतं गमनस्य ज्ञानवद्मात्रेण भवन्तः अनेकानि अज्ञातानि वस्तूनि द्रष्टुं शक्नुवन्ति। भवतः कियत् स्थानं वर्तते इति भिन्नः विषयः भवतः मनः एतत् वस्तु स्थापयितुं भविष्यति। अस्मिन् पुरा मार्गे एकतः भवन्तः द्रक्ष्यन्ति यत् अन्धाः ग्रन्थविश्वासिनः जनाः कोलाहलं, कम्पन् उत्पन्नं कृतवन्तः, वधस्य भयानकाः घटनाः सन्ति। अपरपक्षे भवन्तः उत्तमाः कलाकाराः, सङ्गीतकाराः, कवयः, सन्तः, परोपकारिणः, ईश्वरवादिनः, मानवतावादिनः, आविष्कारकाः, ईश्वरं प्रेम्णा स्त्रियः देवीरूपेण सम्मानं च कुर्वन्तः जनाः द्रक्ष्यन्ति। परन्तु सर्वाधिकम् आश्चर्यजनकं वस्तु अस्ति यत् भवन्तः करिष्यन्ति पश्यन्तु यत् कोटिकोटिमाइलयात्रायां अविराम विवादः, क्लेशः, युद्धः, कलहः, न्यायालयः, न्यायः, अन्यायः, गतिः, संघर्षः च निरन्तरं भवन्ति स्म। ते कदापि न स्थगितवन्तः। अनेकाः पीढयः गताः परन्तु अहं सम्यक् अस्मि। भवन्तः च गलिताः इति विषये युद्धानि निरन्तरं प्रचलन्ति स्म। युद्धात् कश्चित् कुत्रापि विश्रामं न कृतवान्। सर्वं त्यक्त्वा हरिद्वारं गमिष्यामि वा सन्न्यासं नेष्यामि इति कश्चन पुरुषः चिन्तितमात्रेण तत्र नूतनः प्रकारः युद्धः प्रतीक्षते इति दृष्टवान्। यदि कश्चन व्यक्तिः स्वदुःखैः क्लिष्टः आत्महत्या करोति तर्हि शरीरात् निर्गत्य तत्क्षणमेव परेद्वारे तस्य स्वागतार्थं नूतनाः समस्याः प्रतीक्षन्ते। अथ भवन्तः पश्यन्ति यत् अस्मिन् मार्गे कुत्रापि आरामः इति किमपि नासीत्। एतैः युद्धैः सर्वं त्यक्त्वा वैराग्य आश्रमे उपविष्टस्य अपि न मुक्तम्। तदा भवतः मनसि एषः प्रश्नः आगमिष्यति यत् सर्वथा द्विसहस्रवर्षस्य अस्मिन् मार्गे केवलं युद्धाः समस्याः च अभवन् तर्हि एतेषां युद्धानां समस्यानां च किं प्रयोजनम् आसीत्। अस्य प्रश्नस्य उत्तरं भवन्तः अवगन्तुं न शक्नुवन्ति। यतो हि त्वया केवलं पुरागतः भविष्यं गत्वा अस्य जगतः सर्वज्ञत्वस्य सामर्थ्यं न प्राप्तम्। अतएव यदि भवान् एतेषां प्रश्नानाम् उत्तरं दातुम् इच्छति तर्हि कञ्चित् अन्वेष्टुं यः भविष्यात् पुनः पृथिव्या आगतः इति दावान् कुर्वन्। परन्तु भवन्तः तस्य व्यक्तिस्य अन्वेषणम् आरभन्ते एव भवन्तः पश्यन्ति यत् सर्वेषु धर्मेषु सहस्राणि प्रचारकाः गुरवः च सन्ति ये भवन्तः एव अन्विषन्तः इति दावान् कुर्वन्ति। ते अपि सर्वज्ञाः सन्ति। ते च सर्वं जानन्ति यत् किम् इति अस्य विग्रहस्य कारणं भविष्ये किं भविष्यति इति। अथ किं कर्तव्यम्। ते सर्वे पाखण्डिनः ठगाः च स्वदुकानानि उद्घाटितानि उपविष्टाः सन्ति। तेषां बहवः भ्रान्तिकारिणः उत्तराणि भविष्यन्ति परन्तु सम्यक् उत्तरं कदापि न लभ्यते। यतः ये उत्तरं दत्तवन्तः तेषु कश्चन अपि भविष्यात् अर्थात् स्वर्गमार्गात् अत्र न आगमिष्यति स्म। भविष्यं न ज्ञात्वा महत् कारणं यत् जनाः भविष्यमार्गात् आगतः अस्य एकमात्रस्य सच्चिदानन्दस्य आत्मनः सत्यं वचनं न अवगन्तुं शक्तवन्तः। अथ तस्मिन् विश्वासं कर्तुं न शक्तवन्तः। यदि ते अवगतवन्तः वा विश्वासं कृतवन्तः वा तर्हि अतीतं भविष्यं च विस्मरन्तु। तर्हि अस्याः पृथिव्याः गतद्वैशतवर्षेषु कृतासु आविष्कारेषु दोषाणां क्षतिपूर्तिं कर्तुं तेभ्यः तत्क्षणमेव न्यूनातिन्यूनं 10 नोबेल् पुरस्काराः दत्ताः स्यात् यस्मिन् प्रथमः द्वितीयकोरस्य पृथिव्याः च घर्षणात् ऊर्जायाः उत्पत्तिविषये आविष्काराय समर्पितं भवितुम् अर्हति स्म।
प्लूटो ग्रहमार्गात् तृतीयग्रहमार्गं प्रति पृथिवी अत्र आगता आथ तत् दातव्यम् आसीत्। तृतीयं गुरुत्वाकर्षणस्य आविष्कारणं त्यक्तुम् अभवत्। चतुर्थं पंचमं डीएनए मध्ये परिभ्रमणस्य रहस्यस्य प्रकृतौ चक्रस्य च आविष्कारस्य विषये ध्यानं दातव्यम्। षष्ठं जगतः उत्पत्तिम् अन्वेष्टुं ध्यानं दातव्यम्। सप्तमं ज्वालामुखीना लावा आविष्कारेण भूकम्पाः कर्तव्याः भविष्यन्ति। चन्द्रस्य उत्पत्तिविषये आविष्कारः दातव्यः स्यात्। अष्टम पृथिव्याः द्वितीयग्रहे प्राप्तुम् अन्वेषणं त्यक्तव्यं स्यात्। नवमः यदि मंगलग्रहः नूतना पृथिवी भवति तर्हि दशमांशं दातव्यं भविष्यति। युद्धस्य स्थाने पृथिव्याः शान्तिस्थापनस्य अन्वेषणं कर्तव्यं स्यात्। एतादृशानाम् आविष्काराणाम् अत्यधिक संख्या अस्ति। अतएव वयं भविष्ये किं भविष्यति इति अवगन्तुं न शक्तवन्तः, परन्तु अत्र वयं अतीतस्य मार्गस्य विषये वदामः यत् अतीव सुलभं कार्यम् अस्ति। अस्मिन् मार्गे धार्मिकप्रचारकाः अतीतानां ज्ञानं दापयन्ति। तेषां शास्त्रेषु उक्तं पुरावृत्तं न विद्यते, अर्थात् यदा तेषां प्रचारकः 5 वर्षसहस्रपूर्वमिदं घटितं, 10 वर्षसहस्राणि पूर्वं, 15 वर्षसहस्राणि पूर्वमिदं जातम् इत्यादि। 10 वर्षसहस्राणि पूर्वं विस्मरन्तु। 1 घण्टा पूर्वम् इतः पृथिवी कियत् दूरं कुत्र च आसीत् इति कोऽपि भवन्तं वक्तुं न शक्नोति। यदि भवन्तः पश्यन्ति तर्हि केवलं चतुरः उन्मत्तः वा एतादृशं बकवासं वदिष्यति, ततः तानि शृण्वन्तः जनाः अपि तस्मिन् एव वर्गे भवन्ति। परन्तु तेषां वचनं सिद्धयितुं एते जनाः शास्त्राणां साहाय्यं ग्रहीतुं प्रयतन्ते, यस्य वास्तविकता मया सम्यक् व्याख्याता। समग्रतया एतत् मनोरञ्जकम् उन्मादं विना अन्यत् किमपि नास्ति। केषाञ्चन प्रचारकानां ईश्वरस्य विषये सद्भावनाः सन्ति, किन्तु ते अपि अतीतस्य मार्गस्य विषये ज्ञाताः भवितुं न शक्नुवन्ति। अतीतस्य अर्थः यदा मार्गे युगः परिवर्तितः आसीत्। 5,000 वर्षसहस्राणि 15 वर्षसहस्राणि वा घटनाज्ञानं तेषु कस्यापि न भवितुम् अर्हति। अपि च तेषां अस्मिन् मार्गे भविष्यस्य ज्ञानं न भवितुमर्हति, यतोहि एतेषां धर्माणां जनानां कश्चन अपि भविष्यमार्गात् अत्र न प्रत्यागतवान्। यद्यपि अनेक धर्मस्य जनानां भ्रमः भवति यत् तेषां धर्मस्य संस्थापकः भविष्यतः आगतः इति एतत् रहस्यं कथयतु, परन्तु सः तेषां कृते अस्माधानं रहस्यम् एव तिष्ठति। यदि सः भविष्यतः अस्याः पृथिव्यां आगतः स्यात् तर्हि सः सूर्यस्य पृथिव्याः च अन्तरं ज्ञास्यति स्म। सः पृथिव्याः चन्द्रस्य जन्मस्य रहस्यं सहस्रं च रहस्यं ज्ञास्यति स्म। अथ सः भविष्यात् अर्थात् देवलोकात् पुरुषः नासीत्। अतएव त्वं दुर्विचारं मनसा दूरीकर्तुं शक्नोषि। इदानीं मया ग्रन्थविषये अपि दुर्भावाः अपसारिताः, धर्मस्य संस्थापकानाम् अपि दुर्भावनाः अपसारिताः, धर्मस्य प्रचारकाणां विषये अपि दुर्भावनाः अपसारिताः। अधुना अहं भवन्तं वक्ष्यामि यत् इतः भूत भविष्यस्य मार्गं प्रति कथं गन्तव्यं, तथा च प्रकृतेः नियमः कः, अर्थात् कुत्र गन्तव्यः कुत्र न गन्तव्यः इति। प्रथमं लघु उदाहरणं ददामि। यदि 10 माइल दूरे 3 रेल्यानानि समानवेगेन धावन्ति तथा च भवन्तः मध्यरेल्याने उपविष्टाः सन्ति। इदानीं यदि भवान् अग्रिमे रेल्याने वा पृष्ठयाने वा गन्तुम् इच्छति तर्हि कथं गमिष्यति, किं च परिणामः भविष्यति। प्रथमतया किमर्थं गन्तव्यम्? उत्तरं यतोहि केचन ज्ञाताः जनाः अवगन्तुम् आरब्धवन्तः यत् भवतः याने केचन विचित्रवस्तूनि घटितुम् आरब्धानि ये पूर्वं कदापि न अभवन्। ते अवगन्तुं न शक्नुवन्ति, तथा च केचन शङ्कितुम् आरब्धाः यत् एतत् यानम् अग्निना ज्वलति इति, अथवा दुर्घटनासमागमः अन्ते भवेत्। ते अपि सर्वान् यात्रिकान् कथयितुं भीताः यतः अन्यथा सामान्यजनानाम् आतङ्कः भविष्यति, अराजकता भविष्यति। इदानीं एते भयभीताः जनाः भविष्यतः न आगताः, अतएव ते किं भवति किं कर्तव्यम् इति व्याख्यातुं न शक्ष्यन्ति, परन्तु तेषां मनसि एकः विचारः अस्ति यत् यदि ते अन्तरिक्षयानं निर्माय पृथिवीं त्यक्त्वा गच्छन्ति आकाशे, तदा तेषां त्राणं कर्तुं शक्यते। केचन जनाः समयस्य लाभं गृहीत्वा व्यापाररूपेण परिन्तु अपि चिन्तयन्ति। इदानीं अन्तरिक्षयानस्य अन्तरिक्षं गमनानन्तरं किं भविष्यति इति विषये बहवः प्रश्नाः सन्ति।
येषा उत्तराणि अन्वेष्टु तेषां कृते अपि च तेषां धर्मगुरुणा कृते अपि असम्भवं कार्यम् अस्ति ये स्वं ज्ञातवन्तः इति घोषितवन्तः तदपि उत्तरं दास्यामि यत् तत्र गत्वा किं भविष्यति। भाग 4 अतीतेषु गन्तु चत्वारः मार्गाः सन्ति। एक प्रथमः मार्गः एतदर्थं भवतः बहुविषयेषु ज्ञानं भवेत्। यथा सूर्यस्य पृथिव्याः च अन्तरं तृतीयग्रहकक्षायां पृथिव्याः गतिः तस्याः अक्षे पृथिव्याः वेगः दिशा च उत्तरध्रुवः दक्षिणध्रुवः च अक्षांशः देशान्तरः च गुरुत्वाकर्षणः च ततः पृथिवी केन मार्गेण आगता अस्याः पृथिव्याः निर्गत्य अक्षांश देशान्तरमार्गेण कथा आरोहणं कर्तव्यम् इति ज्ञातव्यम्। ततः भवन्तः एकं वाहनं निर्मान्ति यत् चालकरहितं भवति तथा च रोबोट इव अबाधितवेगेन समानदिशि गच्छति। यतः तस्मिन् उपविश्य अतीतं गमनमात्रेण भवतः वयः न्यूनीभवति। कतिपयकोटिमाइल पर्यन्तं यात्रां कृत्वा एतत् शरीरं बालं भूत्वा अन्तर्धानं भविष्यति। अन्यस्मिन् च शरीरे त्वं जरातः बाल्यकालं यावत् गमिष्यसि किञ्चित् कालानन्तरं तत् शरीरमपि समाप्तं भविष्यति। वृद्धावस्थातः बाल्यपर्यन्तं गमनस्य एषा प्रक्रिया अनेकेषु शरीरेषु निरन्तरं भविष्यति। एवं प्रकारेण यदा भवन्तः कतिपयानि लक्षकोटिमाइलानि पश्चात् गच्छन्ति येन भवन्तः 63 वर्षाणि यावत् समये गमिष्यन्ति तदा भवन्तः तत्र आदिशङ्कराचार्यं प्राप्नुवन्ति। तदपि भवन्तः कस्य अक्षांशस्य देशान्तरस्य च अवलम्बते। भवन्तः चलन्ति एतानि पुस्तकानि रचयन्तः सर्वे साधुः महात्मा ऋषयः च भवन्तः अपि प्राप्नुवन्ति। एवं बहुश्रीरान् गत्वा आदिमपुरुषात् वानरपर्यन्तं प्राप्स्यसि। तदा एकः समयः आगमिष्यति यदा त्वं ततः अग्रे गन्तुं न शक्नोषि यतो हि सौरमण्डलस्य सर्वे ग्रहाः तत्र कम्पिताः भविष्यन्ति। ततः त्वं तत्रैव स्थगयसि। ततः यदा नवा पृथिवी तत्र आगमिष्यति तदा त्वां पुनः आनेष्यति। तदा पुनः आगन्तुं 1176 कोटिमाइल पर्यन्तं दीर्घं दूरं भवति। अथ अत्र पुनः आगन्तुं भवतः सार्धसहस्रवर्षं यावत् समयः स्यात्। द्वितीयः उपायः अस्ति यत् स्पेसएक्स वाहनेन मंगलग्रहे अवतरितुं शक्यते। मंगलग्रहे गन्तुं स्पेसएक्स अथवा नासा कंपनी इत्यत्र कथं आवेदनं कर्तव्यमिति तेषां जालपुटात् सूचना प्राप्तुं शक्नुवन्ति। तदर्थं यानि आवश्यकताः भविष्यन्ति ते भवन्तं वक्ष्यन्ति यत् भवतः स्वास्थ्यादिविचार्य भवन्तः तत्र गन्तुं योग्याः सन्ति वा न वा। यदि भवन्तः तेषां जनानां चयनं कुर्वन्ति तर्हि भवन्तः मंगलग्रहे अवतरन्ति। यथा मया अवगतं यत् मंगलग्रहः अस्याः पृथिव्यां आगमिष्यति यथा एव एतत् पृथिव्यां आगच्छति तथैव भवन्तः कीटात् वानरात् आदिमानवं प्रति परिवर्तयिष्यन्ति। आदिशङ्कराचार्यजी प्रथम मनुष्यात् परमानवं यावत् अनेक शरीरेण गच्छन्तं द्रष्टुं शक्नुत। तदपि तस्मिन् समये भवन्तः तस्मिन् पृथिव्यां कस्याः अक्षांशस्य देशान्तरस्य च रेखायाः सन्ति इति अपि अवलम्बते। पूर्वं मृतानां प्रियजनानाम् अपि मिलनं कर्तुं शक्नुत। यद्यपि एतदपि प्रकृतेः नियमविरुद्धम् परन्तु यदि भवता तत्र गन्तुं मनः कृतः तर्हि भवतः इच्छायै। परन्तु यदि भवान् गच्छति तर्हि मम अनुरोधः अस्ति यत् भवान् स्वस्य पुटस्य मध्ये बाइबिल कुरान महाभारत वेद इत्यादीनि अवश्यं गृह्णीयात्। यदि सम्भवं तर्हि लोहेन पाषाणेन वा उत्कीर्णानि कानिचन वस्तूनि स्वेन सह गृह्यतां यतः यावत् भवन्तः कीटात् वानरात् आदिमानवं प्रति परिवर्तन्ते तावत् कागदपत्रे लिखिता सामग्री दीर्घकालं न तिष्ठति। एतत् ज्ञानं प्रदत्तस्य महात्मनः विषये केचन सन्देशाः स्वेन सह वहन्तु येन तत्र अन्ये ज्ञास्यन्ति यत् स्वर्गलोकात् पूर्णविकसितः आत्मा सज्जनानां रक्षणार्थं पृथिव्यां आगच्छति। एतेन श्रद्धया भवन्तः अन्ये च तत्र प्रार्थनाया किञ्चित् समय यापयिष्यन्ति। ते च जनाः अपि चर्चमन्दिरस्य निर्माणेन अस्य आत्मानः कृते प्रार्थना कर्तुं शक्नुवन्ति। यतः तस्मिन् दुःखदमार्गे ईश्वरस्य आगमनमेव जीवनस्य एकमात्र आश्रयः च भवति। 3 तृतीयः विधि अपि सुलभः अस्ति। अनेकेषामर्धं विज्ञातं शेषं वक्ष्यामि ते। अनेके जनाः अनुभवन्ति यत् अस्मिन् पृथिव्यां अराजकता भविष्यति यद्यपि तेषां कृते कि भविष्यति इति अवगन्तुं माइलस्टोन अस्ति।
परंतु ते वाहन द्वारा अंतरिक्षं पलायनस्य योजना विचारयन्ति। यदि भवता अपि तेषां समर्थनं कर्तुं निश्चितं तर्हि अहं भवन्तं वदामि यत् अग्रे किं कर्तव्यम् इति। सर्वप्रथमं भवन्तः पर्याप्तमात्राया भोजनं, जलम् इत्यादीनि च जीवनयापनार्थम् आवश्यकानि सर्वाणि वस्तूनि स्वेन सह नेतव्याः। यतः एतां मात्रं त्यक्त्वा भवतः कृते एताः सुविधाः प्रदातुं शक्नुवन्त्याः माता न भविष्यति। अथवा पुनः प्रयोगस्य साधनरूपेण जलादिकं ग्रहीतुं शक्नुवन्ति। तदनन्तरम् अस्मिन् विश्वे अनेकाः पृथिव्याः सन्ति येषां वायुमण्डलम् अस्याः पृथिव्याः सदृशम् अस्ति। एतदर्थं भवद्भिः अस्मात् सौरमण्डलात् बहिः गत्वा अन्यस्मिन् सौरमण्डले प्रवेशः करणीयः भविष्यति। तत्र भवतः शरीरं वृद्धं भविष्यति, नूतनं शरीरं दातुं माता न भविष्यति। अथ तत्रत्यानां जनानां विमानं चोरयित्वा तेषां अङ्गानां शरीरे प्रत्यारोप्य किञ्चित्कालं यावत् जीवितुं शक्नोषि। यथा 2014 तमे वर्षे मलेशिया विमानसेवायाः विमानम् अदृश्यम् अभवत्, तथैव तत्रत्याः जनाः अपि अवगन्तुं न शक्ष्यन्ति यत् तेषां विमानं कुत्र अदृश्यम् अभवत्, तेषां यात्रिकाणां किं जातम् इति। यतः त्वया मातर्द्रोहः कृतः। मातृद्रोहः कर्तुं च शक्नुवन् जनः किमपि जघन्य पापं कर्तुं शक्नोति। हबल दूरदर्शनेन भवान् ताः पृथिव्याः अन्वेष्टुं शक्नोति। भवन्तः शीघ्रमेव एतत् ज्ञास्यन्ति यतो हि भवतः वैज्ञानिकाः अस्मिन् दिशि कार्यम् आरब्धवन्तः। भवन्तः तत्र गन्तुं शक्नुवन्ति अथवा भवन्तः तत्र अन्तरिक्षे स्थातुं शक्नुवन्ति। तथा च शीघ्रमेव एषा पृथिवी अन्यग्रहतन्त्रं गमिष्यति। अत्र च मङ्गलग्रहः आगत्य नूतना पृथिवी भविष्यति। ततः भवन्तः तस्मिन् नूतने पृथिव्यां स्ववाहनम् अवतरितुं शक्नुवन्ति। एतस्मिन् दुष्कृते अपि भवन्तः अत्र वेदं पठितुं शक्नुवन्ति। भवन्तः स्वकारस्य मध्ये बाइबिल, कुरान, महाभारत इत्यादीनि स्थापयितुं शक्नुवन्ति। तस्मिन् नूतने पृथिव्यां स्ववाहनम् अवतरसि एव किञ्चित्कालानन्तरं कीटात् वानरं, वानरात् मानवं, वानरात् मनुष्यम् इत्यादयः परिणमयिष्यसि। कालान्तरे शङ्कराचार्यजी इत्यनेन सह अपि मिलित्वा सर्वेषां मृतानां प्रियजनानाम् अपि मिलनं करिष्यसि। भवन्तः अनेकानि प्राकृतिकविपदानि, विश्वव्यापारकेन्द्रम् इत्यादीनां आश्चर्यजनकघटनानां, विचित्रमृषावादिना च साक्षात्कारं करिष्यन्ति। परन्तु एषा यात्रा अपि भवतः असङ्ख्यवर्षं यावत् ग्रहीणीयात्। यतो हि सूर्यं परितः सार्धद्विसहस्रक्रान्तिमार्गः कोटिकोटिमाइल् दीर्घः अस्ति। चतुर्थः विधि अतीव सुलभः अस्ति। त्वम् अस्मिन् पृथिव्यां न विश्वसि। अस्याः पृथिव्याः केन्द्रे वर्तमानं महाशक्ति ईश्वरं न विश्वसि। त्वम् गुरुं न मन्यसे। भविष्यमार्गाक्तम् आत्मानं त्वया न ग्रहीतव्यम्। तथा च यदि सम्भवति तर्हि एतेषां चतुर्णां कृते केचन अपशब्दाः प्रयोजयन्तु येन भवतः कार्यं सम्पन्नं भविष्यति। एतानि चत्वारि न गृह्णीष्यैव सत्यं न गृह्णीष्यसि। सत्यं प्रत्याख्यात् मात्रं त्वं मिथ्यानुयायी भवसि। तदा त्वम् एतेषु मिथ्याशास्त्रेषु विश्वासं करिष्यसि। अपरिचिता ये प्रकृतिनियमास्ते मायाधर्मान् अनुवर्तयिष्यन्ति। धनार्जने व्यस्ताः एतेषां धर्माणां गुरुम् अनुवर्तयिष्यन्ति। तदा त्वं भूतमार्गाय सुयोग्यः भविष्यसि। भवान् स्वेच्छया भविष्यस्य मार्गं तिरस्कृत्य अतीतस्य मार्गं स्वीकृतवान्। अत्र भवद्भिः सम्यक् अवगतं स्यात् यत् भविष्यस्य मार्गः देवानां मार्गः, अतीतस्य मार्गः राक्षसानां मार्गः इति। थाईलैंड देशस्य सुवर्णभूम्यन्तर्राष्ट्रीयविमानस्थानके स्थापितायाः समुद्रमन्थनस्य विशालप्रतिमायाः इव विचार्यताम्, यस्मिन् एकस्मिन् पार्श्वे देवाः अपरस्मिन् पार्श्वे राक्षसाः च सन्ति। त्वम् उभयतः भवितुं न शक्नोषि। अर्थात् त्वं गृहे कस्मिंश्चित् मूर्खगुरु पूजसि, महेशशास्त्रे अपि विश्वासं करोषि इति अपि वदसि। न हि सत्यं प्रति वा असत्यं प्रति वा गन्तुं शक्नोषि। असत्यं प्रति गन्तुं आरभमाणमात्रं स्वयमेव अतीतं गमिष्यसि। यतो हि योऽस्याः मातुः आशीर्वादं न गृह्णाति, यः सत्यं न गृह्णाति, यः मेष्वत् स्तुतिक्षुधार्तः, यः केवलं प्रसिद्धेषु धर्मगुरुषु अज्ञानेषु च विश्वासं करोति, यः मिथ्यावस्तूनां समर्थनं करोति, प्रमादं च करोति, सः अयं विश्वः अस्मान् अस्मिन् शिक्षणमार्गे त्यजति।
तथापि इयं पृथिवी मूर्खन् अहंकारं वञ्चकः कृतघ्न व्यक्ति भविष्य अर्थात सत्यलोकं प्रति नेतु न शक्नोति यतो हि तेषां डीएनए मध्ये सत्यस्य अभावात् ते सत्यस्य भित्ति लङ्घयितुं न शक्नुवन्ति अस्मिन् च भूतमार्गे तिष्ठतु। एवं भवतः क्रमिक विकासाय ब्रह्माण्डेन स्वस्य न्यायव्यवस्था स्वस्य डीएनए मध्ये संगणकीकृता अस्ति। भागः 5 अतीतयात्रायाः लाभान्यः लाभाः यतः आगामिनि नूतने पृथिव्या भवन्तः तत्रत्यानां जनानां अपेक्षया वृद्धाः भविष्यन्ति अथ भवन्तः एतत् सर्वम् अत्र दृष्टवन्तः यत् तत्रत्याः जनाः स्वप्नमपि न दृष्टवन्तः स्यात्। यथा यदि भवान् संगीतस्य रचना जानाति तर्हि तत्र संगीतस्य अग्रणी भविष्यति। यदि भवन्तः वस्त्रनिर्माणं जानन्ति तर्हि भवन्तः तत्र तस्य आविष्कारकः भवितुम् अर्हन्ति। यदि भवान् विधिं जानाति तर्हि तत्रत्या जनान् विधिविषये नूतनानि वस्तूनि कथयित्वा प्रभावितुं शक्नोति। यदि भवान् उत्तमः धर्मगुरुः अस्ति तर्हि भवान् तत्र दूरं पुरतः भवितुम् अर्हति। एवं प्रकारेण भवान् स्वकार्ये तत्रत्यानां सामान्यजनानाम् अग्रे भविष्यति। भवन्तः धर्मसम्प्रदायानां संस्थापकः भवितुम् अर्हन्ति, पुस्तकानां लेखकाः भवितुम् अर्हन्ति, सस्यानां उत्पादनं कर्तुं शक्नुवन्ति, पशुपालनस्य पद्धतिः शिक्षितुं शक्नुवन्ति, गुहानां स्थाने फूत्कारस्य च अपेक्षया उत्तमं गृहं निर्मातुं शक्नुवन्ति, उत्तमशस्त्रनिर्माण, दुर्गनिर्माण, अमेरिका इत्यादि महाद्वीपानां अन्वेषण, इलेक्ट्रानिक्सस्य निर्माणम् इत्यादीनि सहस्राणि कार्याणि सन्ति ये भवन्तः कर्तुं शक्नुवन्ति। तेषां मनसि आगमनात् पूर्वमपि भवन्तः किमपि साधयितुं शक्नुवन्ति। इदानीं स्पष्टं भवति यत् यदा भवन्तः एतत् कार्यं कुर्वन्ति तदा भवन्तः बहु धनं प्राप्नुवन्ति अथ भवन्तः तत् धनं भोक्तुं शक्नुवन्ति। तत्र जनान् दासत्वं कृत्वा शासनं कर्तुं शक्नोषि। ते भवन्तं श्रोष्यन्ति। भवन्तः ईश्वरं मन्यते। असंख्यजनाः भवतः कृते कार्यं करिष्यन्ति। भवन्तः यत् वदन्ति तत् करिष्यन्ति। हानिः अस्ति यत् कोटिकोटिमाइलयात्रायाः अस्याः यात्रायाः सार्धद्विसहस्रवर्षं यावत् समयः स्यात्। अस्मिन् यात्रायां प्रतिदिनं नूतन आह्वानं भविष्यति यस्मात् भवन्तः स्वस्य उद्धारणं कर्तुं न शक्नुवन्ति। यदि एकस्मिन् स्थाने रोगः अस्ति तर्हि परस्मिन् विरामस्थाने अन्यः रोगः अस्ति तथा च मार्गे सर्वत्र रोगाः सन्ति। केषुचित् स्थानेषु कर्करोगः अस्ति, अन्यत्र च अन्यः कोऽपि असाध्यः रोगः अस्ति। केषुचित् स्थानेषु दुर्भिक्षं भवति, अन्यत्र महामारी। तत्र खतरनाकाः पुरुषाः, खतरनाकाः राजनेतारः, खतरनाकाः धर्माः, खतरनाकाः धर्मगुरुः, खतरनाकाः व्यापारिणः सन्ति। अतएव मार्गे वधाः, युद्धानि, महायुद्धानि, विश्वयुद्धानि अपि भवन्ति। जनानां मध्ये हिंसा, द्वेषं, वैरं च प्रसारयन्तः धर्माः सन्ति। धर्मसम्प्रदायेषु अपि युद्धं भवति। आदौ एतानि युद्धानि पाषाणशस्त्रैः भवन्ति, परन्तु यथा यथा वयम् अग्रे गच्छामः तथा तथा अत्यन्तं विकसिताः शस्त्राणि विनाशं जनयन्ति इति भासते। प्रारंभे कुटीराणि दृश्यन्ते किन्तु पश्चात् 100 से 150 से 200 तलस्य भवनानि दृश्यन्ते। प्रत्येकस्मिन् क्षेत्रे कियत् अपि विकासः भवति चेदपि सर्वं मार्गं भयं भविष्यति। यतः एषः सर्वः मार्गः द्रोहद्रोहनृत्वञ्चनावञ्चनाद्वेषवैरज्ञानाभिमानचोर्यादिभिः पूरितः अस्ति। तस्य उपरि भूकम्पतिवृष्ट्यः, अनावृष्ट्यः इत्यादयः असंख्याः प्राकृतिकाः आपदाः भविष्यन्ति। मार्गदुर्घटना यस्मात् भवन्तः पलायितुं न शक्नुवन्ति। अतएव भवन्तः सम्पूर्णयात्रायां सर्वदा भीताः भविष्यन्ति। भवतः अग्रिमपदे किं भवितुम् अर्हति इति चिन्तिताः भविष्यन्ति। यद्यपि मया भवद्भ्यः उक्तं यत् अस्मिन् यात्रायां श्वः किं भविष्यति इति कोऽपि न ज्ञास्यति। अतएव भवन्तः प्रत्येकं नूतन आश्चर्यजनकं दृश्यं द्रक्ष्यन्ति। मार्गे सर्वाधिकं भयंकरं तदा भविष्यति यदा भवन्तः एकं शरीरं त्यक्त्वा अन्यं शरीरं गच्छन्ति तथा च एतत् भवतः बहुवारं भविष्यति। भाग 6 अतीतं किमर्थं न गन्तव्यम्। यद्यपि भवतः अन्तःकरणं यत् वदति तत् करिष्यसि, परन्तु यदि मया भवतः अतीतं गन्तुं 4 मार्गाः उक्ताः तर्हि
तर्हि मम कर्तव्यं यत् भवतः पुनरागमनस्य चत्वारः मार्गाः सन्ति। एतत् अस्मिन् जगति प्रकृतेः नियमविरुद्धम् अस्ति। प्रकृतेः नियमानाम् उल्लङ्घनस्य दण्डः नास्ति। परन्तु एतत् भयङ्करं मार्गं गत्वा पृथिवी माता भवन्तं शिक्षयिष्यति यत् पुनः तस्याः प्रति कृतघ्ना न भवेयुः। एतत् न केवलं त्रुटिः अपितु अक्षम्यपापम् अपि अस्ति। एतत् ज्ञातुम् एतावत् दीर्घं कोटिकोटिमाइल् दूरं गन्तव्यं भवति यत् सार्धद्विसहस्राणि वर्षाणि यावत् समयः भवति यदा तु 67,000 माइल् पर्यन्तं यात्रा 1 घण्टे एव समाप्तं भवति। एतादृशं कारागारम् अस्ति यस्य अन्तः भवन्तः नित्यं गमनं च कर्तुम् अर्हन्ति। पृथिवी गोलाकारः सूर्यं परितः परिभ्रमति इति ज्ञातुं भवतः वर्षशतानि यावत् समयः भवति। यदा त्वं एता मात्रं त्यक्त्वा अतीतं गच्छसि तदा त्वं कृतघ्नत्वेन ब्राण्ड प्राप्नोषि। अर्थात् या माता त्वां जनयति, पोषितवती, पालितवती, वस्त्रं दत्तवती, गृहं दत्तवती, जलं दत्तवती, वायुम् अयच्छत्, को जानाति कि त्वां जन्मतः अद्यपर्यन्तं न दत्तवती। अद्य भवतः अस्ति ता त्यक्तुं मनः कृतवान्। अथ भवतः एव निर्णयः भविष्यति। अपि च अस्याः मातुः हृदये उपस्थितः परमपिता, यः भवतः जीवनं स्थापयितुं मातुः गर्भे आगमनात् दिवसात् अद्यपर्यन्तं निरन्तरम् ऊर्जा प्रदत्तवान्, भवतः हृदय निरन्तरं धडकति स्म, भवतः भोजनार्थं फलशाकादिकं वर्धयति स्म। यदि अद्य भवन्तः प्रकाशः, विद्युत् इत्यादीना असङ्ख्यवस्तूनि स्वीकुर्वितुं न कार्यन्ति तर्हि भवतः निर्णयः एव भविष्यति। एषः ईश्वरः कस्यचित् दण्डं न ददाति। दण्डग्रहेण पुरुषस्य स्वस्य निर्णयः एव। आम्, यदि कश्चन स्वस्य त्रुटिदण्डं सहितुं न शक्नोति तर्हि सः निश्चितरूपेण प्रार्थयति यत् ईश्वरः दुःखं न्यूनीकरोतु। ईश्वरः प्रार्थनाद्वारा दुःखं न्यूनीकर्तुं वा निवारयितुं वा शक्नोति, परन्तु ईश्वरः किमर्थं वेदना निवारयिष्यति? यतः तेषां दुःखं समाप्तमात्रेण त्वं सत्पुरुषत्वं त्यक्ष्यसि। तस्य मूलतः दुःखस्य समाप्त्यर्थं सम्पूर्णं मार्गं गत्वा सत्यस्य एतत् द्वारं प्राप्य तत् स्वीकुर्वितुं भवति। सत्यं ज्ञात्वा एतां पृथिवीमात्रं स्वीकृत्य एव दुःखस्य समाप्तिः भविष्यति। सत्यं ज्ञातुम् एकः एव उपायः अस्ति, सः च वेदनाद्वारा। वेदना मनुष्यस्य महान् एकमात्रः गुरुः अस्ति। न कश्चित् दुःखं विना किमपि शिक्षते। वेदना विना एते जीनाः परिपक्वाः न भवन्ति, डीएनए च स्वच्छः न भवति। यदि डीएनए शुद्धः न स्यात् तर्हि तेषु सत्यस्य हस्तलेखः न मुद्रितः भविष्यति, अर्थात् ते मम वचनं न अवगमिष्यन्ति, न च अस्याः पृथिवीमातुः चमत्कारं अवगमिष्यन्ति, न च एतस्य पुरतः प्रणामः कर्तुं शक्नुयुः माता। अतएव अस्मिन् कोटिकोटिमाइल् यात्रायां केवलं वेदना वर्तते। एता पीडान् भुक्त्वा यः आगतः, अथ पुनः एतत् दुःखदं मार्गं मा गच्छ। इदानीं भवता तत् ज्ञात्वा तस्य चमत्कारिक फलस्य आनन्दं लभत। केवलं अग्रे गत्वा स्वस्य कृते हितं कुरुत। प्रश्नः अयं भूकम्पः कदा भविष्यति? उत्तरम् एषः सामान्यः प्रश्नः अस्ति। विषयं ज्ञातुं पूर्वं सर्वे मा एकमेव प्रश्नं पृच्छन्ति यत् एतत् सर्वं कदा भविष्यति। यदि मया तिथयः कथिता स्यात् तर्हि सर्वे स्वसम्पत्त्याः अर्धभागम् आनीत्वा मम पुरतः स्थापयन्ति स्म। परन्तु एषः परीक्षणस्य विषयः अस्ति। प्रथमं भवद्भ्यः ज्ञातव्यं यत् एतत् सम्यक् अस्ति वा अयोग्यं वा। यदि सम्यक् अस्ति तर्हि तदनन्तरं भवन्तः सत्यस्य कृते किं कर्तुं शक्नुवन्ति इति परीक्षिताः भविष्यन्ति। तदा त्वं ज्ञास्यसि यत् अस्मिन् समुद्रस्य मथने त्वं देवपक्षे तिष्ठसि वा राक्षसानां वा। एतत् कार्यं तदा भविष्यति यदा सर्वे स्वस्वदेवसमूहः वा राक्षससमूहः वा गमिष्यन्ति। प्रश्नः कियत् समयः स्यात्? उत्तरं यदा एषा सत्यवार्ता प्रत्येकं व्यक्ति प्रति गच्छति। प्रश्नः तत् कथं सम्भवं भविष्यति? उत्तरं प्रत्येकस्य देशस्य प्रत्येक भाषायां यथाशीघ्रं एता सत्यवार्ता उपलब्धं कृत्वा। प्रश्नः एषा वार्ता जीवने किमपि परिवर्तनम् आनेष्यति वा? उत्तरं यथा एव सम्पूर्णे विश्वे जनाः महान् भूकम्पेन सह यत् परिवर्तनं भविष्यति तत् अवगच्छन्ति तदा एव ये स्वकल्याणम् इच्छन्ति तेषां जीवने परिवर्तनम् आनेतव्यं भविष्यति।
ये स्वजीवने परिवर्तनं न आनयन्ति तेषां जीवने अपि परिवर्तनं भविष्यति परन्तु तत् परिवर्तनं शुभं न मन्ये यतो हि विंशतितलात् प्रथमतलपर्यन्तं पतनं ततः पुनः विंशतितलम् आरोहणं न बुद्धिमान् भागः 7 प्रश्नः एतेन मृत्युः निवर्तते वा भाग्यं परिवर्तयिष्यति वा न महोदय मृत्युः न परिहरितः भविष्यति मृत्युः परिवर्तनः यः अस्य जगतः नियमः अस्ति एषः नियमः अनुसरणीयः मृत्योः पलायन प्रयत्नाः अपि तस्य ग्रहणे एकस्मिन् दिने वा पतन्ति केवलं भेदः स्यात् यत् यदि ते मृत्युभयात् अन्तरिक्षं गच्छन्ति वा पूर्वं गच्छन्ति वा तर्हि तेषां प्रकृतेः नियमानाम् अङ्गीकारः इति ब्राण्ड् भवति मातुः परित्यागस्य पापस्य मातुः प्रति अविश्वासस्य च आरोपः भविष्यति एता मात्रं पुनः कदापि न मिलितुं शक्नुयुः एषः जघन्यः अपराधः अस्ति ईश्वरः कस्यचित् नियमभङ्गस्य दण्डं न ददाति परन्तु अतीतस्य दुःखदमार्गस्य अनुसरणं तेषां स्वकीयः निर्णयः एव प्रतिदिनं कोटिद्वयमाइल् पर्यन्तम् अस्मिन् दीर्घयात्रायां भवन्तः किमपि शिक्षन्ते स्म यथा यथा भवन्तः शिक्षन्ति स्म तथा तथा भवतः डीएनए परिवर्तनं भवति स्म यदि भवान् अद्यत्वे स्वस्य डीएनए इत्यस्य तुलना स्वस्य प्रपितामहस्य डीएनए इत्यनेन सह करोति तर्हि अद्यत्वे भवता डीएनए इत्यस्य बहु सुधारः दृश्यते यदि भवन्तः अद्यतनस्य डीएनए सूचनायाः तुलना वर्षद्वयसहस्रपूर्वस्य सूचनायाः सह कुर्वन्ति तर्हि भवन्तः बहु भेदं पश्यन्ति परन्तु यदि भवान् अद्यतनस्य डीएनए इत्यस्य तुलना तस्य दिवसस्य डीएनए इत्यनेन सह करोति यदा अस्माकं माता प्लूटो इत्यस्य कक्षायां आसीत् तर्हि भवान् आश्चर्यचकितः भविष्यति यत् एषा माता अस्मान् अत्र आनेतुं कियत् परिश्रमं कृतवती डीएनए इत्यस्य प्राकृतिक सम्पादनस्य प्रक्रिया ज्ञात्वा भवन्तः आश्चर्यचकिताः भविष्यन्ति तथा च एषा माता सहस्रवर्षेभ्यः भवतः जीनानां सम्पादनं कथं कुर्वती अस्ति इति डीएनए वैज्ञानिकाः एतत् रहस्यं ज्ञातुं अवगन्तुं च शक्नुवन्ति यः माता अध्यापिका परीक्षिका सुधारिका अपि च जीन्स सम्पादिका अस्ति किन्तु तस्याः बालकान् सिद्धं कर्तुं तस्याः मार्गः अतीव अद्वितीयः अस्ति तस्य एकमात्रम् उद्देश्यं भवन्तं बुद्धिमान् कर्तुम् आसीत् येन भवन्तः स्वमातापितरौ अस्य जगतः विषये च ज्ञातुं शक्नुवन्ति यथा भवान् अतीव उत्तमः व्यक्तिः भवितुम् अर्हति अतएव एतत् मृत्युपरिवर्तनं कोऽपि निवारयितुं न शक्नोति यदि एषः परिवर्तनः न अभवत् तर्हि भवन्तः कोटिकोटिमाइल् पर्यन्तं गत्वा अत्र न प्राप्नुयुः स्म अद्य भवतः हस्ते सेल्फोनः नास्ति यथा मार्गे प्रत्येकं पदे भवता नूतनः आविष्कारः नूतनः अकल्पनीयः स्वप्नः साकारः भवति इति दृष्टः तथैव अवगच्छन्तु यत् अग्रे एकः अकल्पनीयः चमत्कारः अस्ति यः भवतः स्वागतं प्रतीक्षते यः स्वर्गः आल्सो कॉल्ड इति उच्यते वैकुण्ठं मोक्षं वा भविष्ये किं भविष्यति यदि अहं वर्णयामि तर्हि तानि भवतः कल्पितानि इव भविष्यन्ति भवन्तः मा उन्मत्तं वदन्तु यथा 50 वर्षपूर्वं कश्चन जूम फेस्टाइम इत्यस्य विषये कथितवान् स्यात् श्रोतारः तत् काल्पनिकं मन्यन्ते स्म तदा ते वदन्ति स्म यत् अयं व्यक्तिः उन्मत्तः अभवत् तं मानसिक शरणं प्रेषयिष्यति स्म परन्तु भवद्भ्यः एतत् अवगन्तुं सुलभं भविष्यति यत् वयं शिक्षमाणाः च स्मः तथा च यस्मिन् दिने वयम् अस्माकं मात्रं ज्ञास्यामः मानवता च अस्मासु आगच्छति तस्मिन् दिने एतानि सर्वाणि सर्वकाराणि समाप्ताः भविष्यन्ति देशानां सीमाः समाप्ताः भविष्यन्ति अतीतस्य मार्गे ये दो भयानकाः विषयाः अभवन् तेषु एकम् अपि न भविष्यति तथा च तेषां स्थाने एतावन्तः आश्चर्यजनकाः विषयाः भविष्यन्ति यत् अस्माकं भाषासु तान् वर्णयितुं शब्दाः नास्ति परन्तु सत्ये विश्वासं कुर्वन्तः जनाः एव भविष्यन्ति प्रकृतेः नियमान् अनुसृत्य मातुः मनः अवगत्य तस्याः इच्छा अनुवर्तयिष्यन्ति तेषां चिन्तनं भविष्यति मातुः कृते कियत् अपि उत्तमं कुर्वन्ति तथापि न्यूनमेव अस्य जगतः कृते यत् किमपि कुर्मः तत् न्यूनम् अस्ति ते देवा अस्य विश्वस्य रक्षकाः भविष्यन्ति यदि अहम् एकस्मिन् शब्दे वदामि तर्हि ईश्वरः इति स्यात् प्रश्नः एतत् स्वीकृत्य भाग्यस्य तत्कालं परिवर्तनं भविष्यति वा
उत्तरम् अस्मिन् शरीरे निवसन् अस्मिन् मार्गे गर्तैः पर्वतैः वा गन्तव्यं भविष्यति। शतप्रतिशतं परोपकारी, शुद्धः, निर्पापः, सर्वज्ञः, सर्वगुणपूर्णः च स्वर्गलोकस्य आत्मा अस्माकं पृथिव्यां जन्मतः अद्यपर्यन्तं प्रतिदिनं समस्याभिः सह संघर्षं कुर्वन् अस्ति, सामान्य जन्म विहाय। अर्थात यदि कस्यचित् कर्करोगः भवितुम् अर्हति तर्हि अवश्यमेव भविष्यति, यदि कस्यचित् मृत्युः भवितुम् अर्हति तर्हि अवश्यमेव भविष्यति। सर्वं भविष्यति। जगतः धार्मिकजनाः यत् प्रलोभनं कुर्वन्ति तत् न करोमि, यत् फलं विश्वासं कृत्वा दुःखं गमिष्यति। परन्तु इदानीं भवन्तः अवश्यम् अवगतवन्तः यत् भवतः डीएनए मध्ये सत्या सूचना पूरिता एव भवतः जीनानां सम्पादनं भवति, भवतः अनावश्यक दुःखानि च गच्छन्ति। दुःखस्य अर्थः अस्ति यत् एषा माता भवन्तं पाठयति स्म। भवता ज्ञातमात्रेण सत्यस्य कोडिंग भवतः डीएनए मध्ये अभिलेखितं भवति तथा च एतेषां चतुर्णां कृते भवतः चिन्तनं परिवर्तते। 1 पृथ्वी माता, 2 देवलोक आत्मा, 3 महेश शास्त्री, 4 पृथ्वी माता केंद्र में जीवन देने वाला ईश्वर। यथा एव चिन्तनं परिवर्तते सत्यं च डीएनए मध्ये प्रविष्टि तथा अनावश्यक दुःखानां कारणं न अवशिष्यते। अनुशासितं बालकं माता कदापि न स्तम्भयति। तथापि कुटुम्बे वा कार्ये वा अतीव उत्तमः व्यक्तिः भवितुं भवन्तः निरन्तरं संघर्षं कर्तुं प्रवृत्ताः भविष्यन्ति। कियत् अपि उत्तमः भवसि तथापि 10 गुणं श्रेष्ठं कर्तव्यम्। सत्त्वस्य न कश्चित्। भवता अतीव उत्तमः देवरूपः व्यक्तिः भवितुम् अर्हति। एतावत् स्पष्टीकरणं दत्त्वा अपि अहं कस्मैचित् किमपि गारण्टी न ददामि यतोहि एषः सम्पूर्णः निर्णयः केवलं ईश्वरस्य हस्ते अस्याः मातुः हस्ते च अस्ति। एतौ कञ्चित् राजातः दरिद्रं, कश्चित् दरिद्रात् राजानं च कदापि कुत्रापि परिवर्तनं कर्तुं शक्नुवन्ति। ते कदापि मनुष्यात् पशुरूपेण परिवर्तनं कर्तुं शक्नुवन्ति, पशुं मनुष्यरूपेण अपि परिणतुं शक्नुवन्ति। सः सर्वज्ञः सच्चः न्यायाधीशः अपि अस्ति। तेषां न्यायव्यवस्था अतीव सत्या अपि च अतीव विचित्रा यस्मिन् मम हस्तक्षेपस्य अधिकारः नास्ति। किन्तु मया एतस्याः मातुः विषये यत् किमपि कथितं तत् सत्यं। सत्यतः एव हितं भवति। भाग 8 अधुना वर्तमानस्य विषये वदामि। यत् इदानीं भवति तत् पूर्वपृथिव्यामपि घटितम् आसीत्, पूर्वपृथिव्या अपि तथैव भविष्यति। पूर्वपृथिवी अपि चन्द्रं जनयति स्म, तस्य चन्द्रस्य शतप्रमाणं दत्त्वा एषा पृथिवी अपि मम माध्यमेन वदति। इदानीं तदेव भवति, भविष्ये अपि तथैव भविष्यति इति। प्रत्येकं समये जनाः अनेकानि प्राकृतिकानि उत्थानानि भूकम्पाः च दृष्ट्वा भीताः भवन्ति। तेषां पृथिव्याः चन्द्रस्य जन्मनः पूर्वमपि महेश शास्त्री इत्यादयः पुरुषः जनान् कथयति स्म यत् मा आतङ्किताः भवन्तु, मा आतङ्किताः भवन्तु। अन्तिमः भूकम्पः अधुना एव भवितुं प्रवृद्धः अस्ति। अस्मिन् भूकम्पे सर्वे दुष्टाः नष्टाः भविष्यन्ति, सर्वे सज्जनाः रक्षिताः भविष्यन्ति यतः ईश्वरः एव रक्षति। त्वं समुद्रस्य मथने देवानां पार्श्वे तिष्ठसि। राक्षसानां समूहं मुञ्चतु। राक्षसानां पुस्तकानि त्यजतु। त्वं सत्पुरुषः भवसि। सत् भवितुं परिश्रमं कुर्वन्तु। शीघ्रं सत्यस्य सूचनाभिः स्वस्य डीएनए पूरयन्तु। सत्पुरुषत्वेन सह 2 त्वं पृथिवी मातुः सेवा करोषि। पृथिवी मातुः सेवायाः अर्थः अस्ति यत् एते सर्वे बालकाः तस्याः मृत्तिका निर्मिताः अस्याः मातुः बालकाः एव सन्ति। तेभ्यः कथ्यतु यत् अग्रे किं भविष्यति। स्वार्थग्रन्थैः एते बालकाः भ्रष्टाः अभवन्। एते बालकाः अतीव नष्टाः सन्ति, अतीव भ्रान्ता, अनेक समस्याभिः परितः सन्ति। मद्यपानानन्तरं भवतः प्रश्नानाम् उत्तराणि अन्विष्यन् औषधं सेवित्वा तेषां दुःखं विस्मर्तुं प्रयत्नः। संसारे घोरत्म विपत्तिं दृष्ट्वा तेषां मनः कम्पते। अस्य भ्रमस्य उत्तरम् अन्विष्य ये सफलाः भवन्ति तेषां सुकृतेषु रुचिः न भवति, ते सुखिनः भवन्ति। ये तु असफलाः न अवगच्छन्ति किं कारणमिदम्। सर्वेषां मनसि बहवः प्रश्नाः सन्ति।
किमर्थं मम कार्यं नष्टम् अभवत्? किमर्थं असफलः अभवम्? किमर्थं मया विवाहः न कृतः? किमर्थं मया तलाकः प्राप्तः? किमर्थं व्याधिः मा परितः आसीत्? मम प्रियजनः किमर्थं सहसा मृतः? मम व्यापारः किमर्थं न प्रगतः? मम जीवने इयं समस्या किमर्थम् आगता इत्यादि। तेषां समस्याः अतीव जटिलाः सन्ति। एतेषां समस्यानाम् उपरि तस्मादपि महती समस्या अस्ति यत् एते जनाः स्वसमस्यानां समाधानं अन्वेष्टुं प्रस्थाय एव तेषां समस्यानां समाधानं कर्तुं दावान् कुर्वन्तः बहवः विज्ञापनाः माध्यमेषु पश्यन्ति। एतेषु धर्माणां बृहत् नेता, ज्योतिषी, वास्तुशास्त्री, टैरो कार्ड रीडर, फेस रीडर, भाग्यविदः, मनोचिकित्सकाः, जादूग्राः, धार्मिक प्रचारकाः च अत्र समाविष्टाः सन्ति। एते सर्वे जनाः भ्रान्तानां जनानां साहाय्यं कुर्वन्ति तथा च जीवनयापनं कुर्वन्ति, परन्तु केचन जनाः स्वसाम्राज्यस्य वर्धनस्य उद्देश्यं कृत्वा तान् अधिकं भ्रामयन्ति, निर्लज्जतया च तेभ्यः मोक्षमपि प्रतिज्ञायन्ते यतो हि भ्रमस्य परिणामे द बिजनेस ऑफ अनृतः अस्मिन् मार्गे अतीव शीघ्रं प्रफुल्लते। तस्मिन् अतीते अपि तथैव द्रक्ष्यसि। कश्चन पुरुषः वदिष्यति स्म यत् भ्रमः मा भवतु। यं पृथिवी अमावस्या जनयितु गच्छति, अत एव एतानि सर्वाणि अपूर्व घटनानि भवन्ति। चिन्ता मास्तु। एता पृथिवी मात्रं विश्वस्तु। अस्मिन् ईश्वरे विश्वासं कुरु। सः समयः अपि गतः। एषः अपि न स्थास्यति किन्तु एषः इतिहासः एव तिष्ठति। किञ्चित् उत्तमम् इतिहासं कुरु। सुखी भव। प्रतिदिनं प्रार्थना कुर्वन्तु। एषा माता बहु दत्तवती अस्ति। भवन्तः प्रत्येकं प्रार्थनाया याचन्ते स्म, एषा माता च भवन्तं ददाति स्म। मया भवद्भ्यः बहु दत्तम्, अधुना तेभ्यः बालकेभ्यः किञ्चित् ददातु ये तद्विना शारीरिकं मानसिकं च बहु दुःखं प्राप्नुवन्ति। ते अपि अस्याः मातुः सन्तानाः सन्ति। अधुना प्रार्थनाया याचना त्यजतु। इदानीं प्रार्थयमानः कथयतु, मातः, अद्य अहं भवतः बालकानां कृते किं कर्तुं शक्नोमि? अस्मिन् समुद्रस्य मथने देवानां प्रति आगच्छतु। अस्मिन् सत्कार्ये यः प्रथमः आगच्छति सः प्रथम संख्या प्राप्नोति, यः अन्तिमः आगच्छति सः अन्तिमः संख्या प्राप्नोति। अत्र सर्वं स्पष्टम् अस्ति। सर्वं जगत् राक्षसानां पक्षे अस्ति। त्वं शीघ्रं देवान् प्रति गच्छसि। भविष्यं प्रति पश्यन्तु। जातिविकासस्य प्रगतिशील मार्गे अग्रे गच्छन्तु। यथा प्रसवकाले प्रसवमातुः मातुः किञ्चित् आश्रयः बहु दूरं गच्छति, तथैव चन्द्रं प्रसवन्त्याः मातुः किञ्चित् आश्रयः दत्त्वा भवतः कृते लाभः भविष्यति अपि। वस्तुतः एषः सम्पूर्णः मार्गः कष्टैः परिपूर्णः अस्ति। परन्तु अस्मिन् समये कष्टानि भिन्नप्रकारस्य सन्ति यतो हि युगः परिवर्तमानः अस्ति। यदि विनाशकारी प्राकृतिक घटना, महामारी वा विनाशकारी युद्धं वा दृश्यन्ते तर्हि मा आतंकिताः भवन्तु। अमावस्या जन्मकालोऽयं सत्यवार्तात् एव सत्यसनातन धर्म इत्यपि कथ्यते। युग परिवर्तने सत्यं स्थापितं भवति। यह स्थापना प्रतिमा स्थापनवत् न, अपितु एषा वार्ता अस्ति यस्मिन् पृथिवी माता कस्यचित् पुरुषस्य माध्यमेन कष्टं गच्छन्ती न जगतः जनानां कृते वदति यत् मा आतंकिताः भवन्तु। चिन्ता न कुर्वन्तु। भविष्यम् एव अस्ति इति अग्रे अतीव उत्तमं महत् भविष्यति। एतावत् उत्तमं भविष्यति यत् भवन्तः कल्पयितुं अपि न शक्नुवन्ति। केवलं मम सर्वान् बालकान् वदन्तु यत् किञ्चित् कालं प्रतीक्षन्तु, उत्तमाः दिवसाः आगच्छन्ति। एषा न केवलं वार्ता, ईश्वरस्य अन्वेषणम् अपि अस्ति। अद्य विश्वेन भवद्भ्यः ईश्वरस्य दानं दत्तं यस्य अन्वेषणं लक्षशः वर्षाणि यावत् प्रचलति स्म। एतत् भवतः कृते उपहारम् अस्ति। विश्वं भवतः प्रति अतीव दयालुः अभवत्। यस्य माध्यमेन जगत् दत्तं तस्य व्यक्तिस्य आदरं कुरु। त्वं अपि परेभ्यः ददासि। सर्वेषां लाभः भविष्यति। सर्वे मानसिकरूपेण स्वस्थाः एव तिष्ठन्ति। कस्यचित् मनसि संशयः न भविष्यति। शारीरिकरूपेण अपि सर्वे स्वस्थाः भविष्यन्ति।
सर्वेषां भोजनं सामान्य सुविधाः च प्राप्नुयुः। लोके शान्तिः ज्ञानं प्रेम च भविष्यति। प्रत्येकं गृहे ज्ञानं प्रेम शान्तिः च भविष्यति। कलहस्य सहस्राणि वर्षाणि गतानि। अवशिष्टानि कतिचन दिवसानि प्रकृतेः अंके शान्तिपूर्वकं यापयन्तु। एतत् शाश्वतं पुस्तकम् अस्ति। एतत् ज्ञानपुस्तकं तदा प्रकाशितं यदा पूर्वपृथिवी द्वितीयग्रहमार्गं गमनात् पूर्वं चन्द्रस्य जन्मनः सज्जता कुर्वती आसीत्। ततः पूर्वमपि यदा यदा पूर्वपृथिवी स्वस्य कार्यकालं समाप्तं कृत्वा देवलोकं गन्तुं सज्जा आसीत् तदा तदा प्रकाशितम् आसीत् तृतीयग्रहमार्गः। अस्मिन् काले भविष्ये च पृथिव्यां च लिखितम् अस्ति। एतत् पुस्तकं तदा लिखितं भविष्यति यदा सूर्यः सार्धद्विसहस्रक्रान्ति सम्पन्नं करिष्यति। अन्यग्रहमार्गं गमनात् पूर्वं नवचन्द्रं जनेतु सज्जः भविष्यति। भागः 9 महान् भूकम्पात् पूर्वं मार्गस्य चयन प्रश्नः कट्टरता मानसिक रोगः अस्ति वा? आम्। धर्मः विज्ञानं च सत्यं असत्यं च भेदं कर्तुं न शक्नुवन्ति। आत्हते मानवतायाः कल्याणस्य मार्गं दर्शयितुं न शक्नुवन्ति। एतयोः मध्ये कियत् अपि उन्नतिः भवति अर्थात् एतयोः कियत् अपि प्रगतिः भवति। यावत् ते एतत् सत्यं न स्वीकुर्वन्ति तावत् मानवतायाः कोऽपि लाभः न भवितुम् अर्हति। अस्मिन् परिवर्तनशील जगति अस्माभिः असत्यं परित्यज्य सत्यं स्वीकुर्यात्। समग्रे जगति सर्वेषां जनानां कृते एकः एव माता अस्ति, एकः एव ईश्वरः अस्ति, अतः एकः एव धर्मः अस्ति। यः स्वकल्याणमिच्छति सः हठं त्यक्त्वा स्वस्य त्रुटिं स्वीकुर्यात्। एतामात्रं नमनं कर्तव्यं च भविष्यति। अस्माभिः च सम्यक् मार्गे गन्तव्यं भविष्यति। कः सम्यक् मार्गः कः दुष्टः मार्गः? एतस्य व्याख्यानात् पूर्वं केचन उदाहरणानि दास्यामि। मम अतीव निकटः प्रेमी सज्जनः अस्ति। तस्य जीवने बहवः समस्याः सन्ति। इदानीं भवतु यत् ईश्वरः तान् अधिकं बुद्धिमान् कर्तुं समस्या ददाति अर्थात् तान् विषयान् शिक्षितुं यत् ते कदापि शिक्षितुं न शक्तवन्तः। बहु व्याख्यानस्य अनन्तरम् अपि अवगन्तुं न शक्तवन्तः, परन्तु तेषां हिताय शिक्षणम् अतीव महत्त्वपूर्णम् अस्ति। अन्यत् कारणं भवितुम् अर्हति यत् ते अस्मिन् जीवने काचित् त्रुटिं कुर्वन्ति यस्य विषये ते न अवगताः सन्ति। एतत् द्वितीयं कारणं स्पष्टम् आसीत्। ते कस्यचित् व्यक्तिस्य मूर्तिं स्वगृहस्य मन्दिरे स्थापयित्वा पूजयन्ति स्म। ते तस्मिन् फोटो मध्ये यः पुरुषः अस्ति सः महात्मा ईश्वरः सर्वदुःखानाहरकः इति मन्यन्ते स्म। परन्तु यथार्थतः सः महात्मा न अपितु एकः पिशाचः आसीत् यः साधुवेषेण जनानां जीवनं भ्रमयित्वा क्रीडति स्म। अदेवं व्यक्ति देवं मन्यते अपराधः अज्ञानं गुरुत्वेन गणयितुम् अपि हानिकारकम्। मम द्वयोः त्रुटयोः चिकित्सा आसीत्। यदि ईश्वरः तान् शिक्षितुं दुःखं ददाति तर्हि तान् तेषां वास्तविक पितुः वास्तविक मातुः च परिचयं कृत्वा मातुः भविष्यस्य योजनानां विषये वदिष्यामि स्म। यदि मया तेभ्यः अपि विनयशीलत्वस्य, सत्पुरुषत्वस्य, सम्यक्मार्गस्य च गमनस्य विषये अपि कथितं स्यात् तर्हि तेषां अनावश्यक दुःखानि ये एषा माता तेभ्यः पाठयितुं ददाति स्म तानि गतानि स्यात्। यदि च ईश्वरः तत् दुःखं ददाति यतो हि सः जनान् दुष्टं पुरुषं ईश्वरं मन्ये पूजयितुं करोति तथा च जनानां मध्ये असत्यस्य प्रचारं करोति। यः देवः नास्ति सः ईश्वरः इति उच्यते, यः अज्ञः पुरुषः गुरुः इति उच्यते। एषा त्रुटिः अपि प्रथमदोषस्य सदृशी आसीत्। अस्याः त्रुटिः अपि मम समाधानम् आसीत्। तान् वदिष्यामि स्म यत् तत् फोटो बह्यः कचरे क्षिपन्तु, एतत् असत्यं मा प्रचारयन्तु, कण्ठे पिशाचस्य लॉकेटं कृत्वा मा भ्रमन्तु। सः कोऽस्ति किञ्च इति भवन्तः न जानन्ति। यदि भवन्तः अग्रे गन्तुम् इच्छन्ति तर्हि एतानि कार्याणि कुर्वन्तु। यदि पूजा कर्तुम् इच्छसि तर्हि भगवतः लक्ष्मीनारायणरूपेण मातरं पितरं च भजस्व। अथवा यदि जलं दत्त्वा शिवलिङ्गं पूजन्ति तर्हि शिवः पृथिव्याः गर्भे देवः शक्तिः च पृथिव्याः माता इति मनसि धारयन्तु। यदि सम्यक् पूजा करोषि तर्हि सम्यक् फलं प्राप्स्यसि। मूर्खता कस्यचित् सुखं दातुं न शक्नोति। इदानीं यतो हि तस्य सज्जनस्य बहु प्रेम करोमि स्म, तस्य दुःखानां निराकरणं मम हृदयात् इच्छामि स्म।
परन्तु तदर्थं मम विकल्पद्वयम् एव आसीत्, किन्तु मम साहसः नासीत् यत् अहं तस्मै सत्यं वक्तुं शक्नोमि, यतोहि यदि अहं वदामि तर्हि तस्य मनसि आतङ्कः उत्पद्यते स्म। अतएव मया शान्तिमार्गं स्वीकृत्य श्रेयः इति चिन्तितम्। द्वितीयम्, अहम् अतीव प्रियः सज्जनः अस्मि यः असङ्ख्यपुस्तकानि पठितवान्। तस्य मनः सर्वेषां पुस्तकानां पुस्तकालयः इति अवगच्छन्तु। अतीव समीपस्थः अपि अहं तान् किमपि वक्तुं न शक्तवान्, यतोहि ते मम शिक्षायाः स्थाने सहस्रवर्षीयः महात्मा हिमालयस्य गुहासु निवसति, अथवा तादृशं ज्योतिषी पूर्वमेव तादृशं भविष्यवाणी कृतवान् इति वदन्ति, इति वा तादृशं पुस्तकं लिखितं कस्यचित् पर्वतस्य कस्मिंश्चित् शिलाया रुमालं दत्त्वा कस्मिंश्चित् पुरुषः पुत्रं प्राप्तवान्, कस्मिंश्चित् पुस्तके पठित्वा वा कर्करोगः अपि चिकित्सितः इत्यादि। दो एवं तस्य उन्मादस्य अन्तः नासीत्, सः मम ज्ञानं कथयति स्म। यदि मया तेभ्यः सम्यक् कथितं स्यात् तर्हि तेषां सर्वा अज्ञानं गता स्यात्, तेषां लाभः अपि स्यात्। यः तु पूर्णाज्ञानस्य पेटिस्थितः उपविश्य 100% सम्यक् इति मन्यते सः न भ्रष्टः भवेत्। अतएव अहम् इच्छामि चेदपि तेषां किमपि हितं कर्तुं न शक्नोमि। मया दृष्टाः बहवः मुस्लिम शिक्षकाः स्वमद्रसेषु बालकान् शिक्षयन्ति यत् पृथिवी स्थिरा अस्ति, सूर्यं परितः न परिभ्रमति इति। एतत् सर्वम् असत्यं, विज्ञान दोषम् इत्यादि। दो अनेके जैन बौद्ध जनाः शास्त्रेषु लिखितवत् कठिन जीवनं यापितवन्तः। अमेरिका इत्यादिषु देशेषु बहवः सिक्खजनाः स्वधर्मस्य आचरणार्थं केशान् पगडी च धारयन्ति, भयस्य छायायां च जीवन्ति, तदपि 9 से 11 तः परम्। बहवः ख्रिस्टियानः, यहूदी, अमीश इत्यादयः जनाः स्वधर्मस्य नाम्ना सम्पूर्णं जीवनं बलिदानं कृतवन्तः। न तु कठिनतपस्य फलं न प्राप्नुयुः इति भावः। यदि एतेषां धर्माणां अनुसरणं कृत्वा सः किमपि मानवीयं कार्यं कृतवन्तः तर्हि तदपि फलम् अवश्यमेव प्राप्नुयुः। यदि ते सत्यस्य अन्वेषणार्थं एतत् सर्वं कुर्वन्ति स्म तर्हि ते मात्रं ज्ञास्यन्ति स्म, किन्तु यदि केवलं शो एव स्यात् तर्हि ते सर्वे एकस्मिन् एव मार्गे एव तिष्ठन्ति स्म। ते 20 वर्षपर्यन्तं 1176 कोटिमाइल पर्यन्तं यात्रां कृतवन्तः। ततः 2021 तमे वर्षे पुनः महेशशास्त्री इत्यस्य एतत् सन्देशं पठिष्यामः। यतः मूर्खता कस्यापि समस्यायाः समाधानार्थं विकल्पः नास्ति। सत्यं न स्वीकृत्य ते भविष्यं प्रति गन्तुं न शक्नुवन्ति, सत्यलोकं गन्तुं न शक्नुवन्ति, मोक्षं प्राप्तुं न शक्नुवन्ति। मोक्षं प्राप्तुं तेषां स्वीकारः करणीयः भविष्यति यत् पृथिवी स्थिरा नास्ति अपितु सूर्यं परितः परिभ्रमति, तथा च एषा माता अस्मान् प्लूटो ग्रहात् अत्र आनीतवती। एतेन सह अनेक 1000 विषयाः ज्ञात्वा अस्माभिः एतत् सत्यं स्वीकुर्यात्। अस्माभिः स्वीकरणीयं यत् एषा माता एव मोक्षदात्री, सा एव अस्मान् सत्यलोकं नयति, न तु अन्यः। अस्माकं दुर्मार्गं त्यक्त्वा भविष्यस्य एतत् मार्गम् आरोहणं कर्तव्यं भविष्यति। अस्माभिः एतस्याः पृथिवी मातुः आज्ञापालनं कर्तव्यम्। सद्भावोऽपि कदापि कस्यचित् न त्यजति, दुष्टोऽपि कस्मैचित् न त्यजति। यदि कश्चित् धनिकः अस्ति तर्हि तस्य कारणम् अस्ति, यदि कश्चित् दरिद्रः अस्ति तर्हि तदपि कारणम् अस्ति। यदि कस्यचित् जीवने बहु सुखं भवति तर्हि तस्य कारणं भवति, यदि कस्यचित् जीवने बहु दुःखं भवति तर्हि तदपि कारणम् अस्ति। इत्यस्मै पुरुषः अतीव उत्तमः भवति, परन्तु सः अपि अतीव दुःखी भवति, यतोहि तस्य सत्पुरुषस्य अपि उत्तमत्वस्य संभावना वर्तते। यदि सः अतीव दुःखितः अस्ति तर्हि सः अतीव उत्तमः भविष्यति, यदि सः सत्यं ज्ञात्वा अवगच्छति तर्हि सः 10 गुणः श्रेष्ठः भविष्यति। प्रत्येकं दुःखस्य कारणं भवति, प्रत्येकं सुखस्य अपि कारणम् अस्ति। सर्वस्य कारणम् अस्ति। अत्र अकारणात् किमपि न भवति न भविष्यति। यदि भवान् सत्कार्यं कुर्वन् अस्ति तर्हि भवतः जीवनम् उत्तमः भवितुम् अर्हति, परन्तु भवान् कियत् अपि सत्कार्यं कृतवान् एतां मात्रं दत्तकं विना त्वन्तया सह अग्रे गन्तुं न शक्नोषि। यथापि भवतः जीवनं पुरा भद्रं भवतु, तस्मिन् कष्टानि राजापि न मुञ्चन्ति। जीवनस्य कठिनतम दिनानि स्मर्यताम्।
पुनः ते एव दिवसाः आगमिष्यन्ति। पुनः तथैव कष्टं गन्तव्यं भविष्यति। किमर्थं पुनः तान् कठिनान् कालान् आमन्त्रयसि? केवलम् अस्य जीवनस्य कठिनतमस्य घटनायाः विषये एव वदामि। यदि भवन्तः अनेकानां पूर्वजीवनानां सर्वाणि घटनानि जानन्ति तर्हि भवन्तः स्तब्धाः भविष्यन्ति। यतः वयं यथा यथा पृष्ठतः गच्छामः तथा तथा कठिनाः कष्टप्रदाः घटनाः वर्धन्ते। अस्मिन् समये भवतः समीपे विद्युत्, दूरदर्शनं, भोजनालयाः, चिकित्सालयाः, विद्यालयाः, वस्त्राणि, मनोरञ्जनस्य, परिवहनस्य च साधनानि सन्ति। एतानि सर्वाणि वस्तूनि अधुना एव आगतानि। 9 कोटिमाइल् पर्यन्तम् अर्थात् सार्धसहस्रवर्षपर्यन्त यात्रायाः कृते एतानि विना भवद्भिः यात्रा कर्तव्या भविष्यति। यत् त्वं गतवान् पुनः गमनाय सज्जः असि। न कल्पयितुं शक्नोमि यत् सा यात्रा कियत् कठिना भविष्यति विना किमपि साधन। किमर्थं तानि दुर्कालानि गन्तुम् इच्छसि? कञ्चित् धर्म न स्थापयामि किन्तु सत्यं स्थापयामि। न कश्चित् वैज्ञानिकः जानाति यत् वयं प्लूटो ग्रहात् अत्र आगताः। यदि सः ज्ञास्यति तर्हि सः तत् अङ्गीकारं कर्तुं न शक्नोति। सत्यं वदामि यत् एतत् पूर्वं घटितं भविष्ये च एतत् भविष्यति। सर्वधर्मविज्ञानेषु सत्यं वदामि यत् तेषु कश्चन अपि अतीतस्य मार्गं न जानाति, न च भविष्यस्य मार्गं जानाति। लघु उदाहरणं ददामि। 2021 तमस्य वर्षस्य फेब्रुवरी मासे यदा नासा संस्थायाः मंगलदैर्घ्य मंगलग्रहे अवतरत् तदा ते ज्ञातवन्तः यत् तत्र वायुः अस्ति इति। सहस्राणि वस्तूनि मम पुस्तके लिखितानि सन्ति यत् 36 वर्षपूर्वं प्रकाशितम् आसीत्। एते वैज्ञानिकाः मंगल मिशन SSI, हाइड्रोन कोलाइडर इत्यत्र व्ययितस्य धनस्य परिमाणेन विश्वस्य सर्वाणि दारिद्र्यं दूरीकर्तुं शक्नुवन्ति। तथैव एते धर्मगुरवः, पोपस्य वैटिकनगरम् इत्यादयः 4 धर्माः स्वस्य प्रत्येकस्मिन् आराधनास्थाने निक्षिप्तेन धनेन सम्पूर्णस्य पृथिव्याः सर्वाणि दारिद्र्यं निर्मूलयितुं शक्नुवन्ति। जगति यत् दारिद्र्यं भवन्तः पश्यन्ति तत् पृथिवीमातुः न दत्तं किन्तु धर्मगुरुणा मूर्खताया परिणामः। अत्यन्तं लोभी व्यापारिणा अतृप्तक्षुधा राजनैतिकनेतृणां नाम आर्दक्षुधायाः परिणामः। एतेषां मूर्खनेतृणां किमर्थम् अनुयायी अभवः? किमर्थं त्वं तादृश पापं कुर्वता समूहानां सदस्यः अभवः? किमर्थं त्वं मूढमार्गे स्थातुमिच्छसि? बहवः पुरोहिताः अतीव दरिद्राः सन्ति। ते जानन्ति यत् ते दुष्कृतं कुर्वन्ति परन्तु यदि ते न कुर्वन्ति तर्हि ते कि खादिष्यन्ति? भवतः अपि एतादृशी बाध्यता अस्ति वा? एते मूर्खाः धार्मिकाः वैज्ञानिकाः जनाः अत्र एव तिष्ठन्ति। एतेषां मूर्खाणां कश्चन अपि भविष्यमार्गं प्रविष्टुं न शक्नोति। यतः भविष्यस्य मार्गः मूर्खाणां मार्गः नास्ति। अतएव तत्र दुःखं शोकं वा नास्ति। यथा बहवः मूर्खाः पृथिवी स्थिरा न भ्रमति इति मन्यन्ते, तथैव ते अस्याः मातुः अन्न खादन्ति, सहस्रकोटिमाइल् पृष्ठतः निवसन्ति। यतः तस्य धार्मिकयात्रा आरब्धा आसीत् तस्मात् स्थानात् पुनः तस्य धार्मिकयात्रा आरभ्यते। अर्थात् यदि तेषां धर्मः 1350 तमे वर्षे स्थापितः तर्हि परस्मिन् पृथिव्यां अपि तेषां धर्मः 1350 तमे वर्षे स्थापितः भविष्यति। परन्तु अन्त्यपर्यन्तं ते न पृथिवीमात्रं न सत्यं विश्वासिष्यन्ति। यस्मात् विरामात् ते धार्मिकयात्राम् आरभन्ते तस्मात् पूर्वम् आदिमाः मानवाः कालखण्डे बन्दी इव तिष्ठन्ति। मम सरलतमपि वस्तु अवगच्छन्ति चेदपि ते न अवगच्छन्ति इति वक्ष्यन्ति। अहमेव अस्मिन् पृथिव्यां धर्मगुरुः यस्य समक्षे ईश्वरेण एतानि रहस्यानि प्रकाशितानि। अहमेव धर्मगुरुः अस्मि यः पृथिवीमातुः अस्याः यात्रायाः विषये जानामि। यः ईश्वरं जानाति, यः स्वर्गं जानाति, यः नरकं जानाति, यः येशुं जानाति, यः कृष्णं जानाति, यः शिवं जानाति। यस्य अनुयायी भूत्वा कोऽपि मूर्खः जिज्ञासुः विद्वान् भवितुम् अर्हति। तस्य अनुयायी भूत्वा भवतः कुटुम्बं ज्ञानं आगन्तुं शक्नोति। तस्य अनुयायी भूत्वा भवतः जीवने नूतन सुखं आनेतुं शक्नोति। अहमेव धर्मगुरुः यः ईश्वरस्य विषये मृषा न वदामि। कः जनान् न वञ्चयति, कः जनान् न भ्रमयति।
प्रत्यक्षसाक्ष्यस्य अनुमानात्मकसाक्ष्यस्य च आधारेण सर्वं वक्ष्यामि। शब्दानां प्रमाणार्थं मम स्थान नास्ति, अर्थात् मिथ्याग्रन्थानां प्रमाणम्। स्वर्गः ईश्वरः आत्मा स्वर्गः सर्वं तत्र, किन्तु काल्पनिक नास्ति। प्लैनेट फाइंडर एप इत्यनेन भवान् स्वस्य सेल्फोने अपि देवलोकं नरकं च द्रष्टुं शक्नोति, अथवा दूरदर्शनेन विना वा निर्मले आकाशे द्रष्टुं शक्यते। तेषां ग्रहमार्गस्य स्वरूपं, तेषु निवसता जीवानां विकासप्रक्रिया च मम वीडियोतः ज्ञातुं शक्नुवन्ति। गूगलस्य अनेकेषु जालपुटेषु DNA इत्यस्य फोटो अपि द्रष्टुं शक्नुवन्ति। विशिष्टं DNA युक्तस्य प्रत्येकस्य व्यक्तिस्य व्यवहारात् अपि विशिष्टं स्वभावं द्रष्टुं शक्नुवन्ति। यत्किमपि वदामि सत्यं वदामि, मम उत्तराणि अपि सत्यानि सन्ति। भागः 10। यदि कोऽपि मां प्रश्न पृच्छति तर्हि मम उत्तराणि एतादृशानि भविष्यन्ति। प्रश्न: भवान् ईश्वरं जानाति वा? उत्तर: आम्। प्रश्न: ईश्वरः कुत्र अस्ति? उत्तरं: भवतः पादयोः अधः 3500 मीलम्। प्रश्न: ईश्वरः सर्वव्यापी इति किमर्थम् उच्यते? उत्तरम्: ऊर्जारूपेण सर्वत्र वर्तमानत्वात्। प्रश्नः: स्वर्गः इतः कियत् दूरम् अस्ति? उत्तरं: 258,000,000 माइल। प्रश्नः: इतः नरकं कियत् दूरम् अस्ति? उत्तरं: 4,86,000,000 माइल। प्रश्नः: कर्मलेखः कुत्र स्थापितः? उत्तरं: DNA मध्ये। परन्तु यदि भवान् कस्यचित् धर्मस्य प्रचारकं प्रति एतादृशान् प्रश्नान् पृच्छति तर्हि सः कदापि न वक्ष्यति यत् तस्य ज्ञानं नास्ति। यतः सः स्वमूर्खता स्वीकृत्य ईश्वरं न जानामि इति सत्यं वदति, तदा एव तस्य सर्वे सत्या आत्मानुयायिनः तं त्यक्त्वा पलायिष्यन्ति। अतएव नकली गुरुनकली अनुयायिनां मध्ये एषा समग्र प्रक्रिया क्रीडा सत्यस्य गठबन्धनम् अस्ति। एषः एकः समझौता अस्ति यत् त्वं ईश्वरं जानासि इति मृषा वदसि, तथा च वयं मृषा वदिष्यसि यत् त्वं ईश्वरं जानासि वा त्वं ईश्वरः इति मृषा वदसि, तथा च वयं त्वं ईश्वरः इति मृषा वदिष्यामः। एवम् अस्माकं द्वयोः कार्यम् अग्रे गच्छति। यदा कस्मिंश्चित् कालेन जगत् ज्ञास्यति यत् पोपः येषु न जानाति स्म, अथवा शंकराचार्यः शिवं न जानाति स्म, अथवा कश्चन कोटित्यः गुरुकृष्णं न जानाति स्म, तदा कथं भवति? एकः प्राध्यापकः अद्यावधि विज्ञानस्य ज्ञानं नासीत् चेदपि गत 25 वर्षेभ्यः कस्मिंश्चित् ग्रामे विज्ञानं पाठयति इति ज्ञात्वा भवतः कथं भवति स्म? सः वस्तुतः व्यापारी आसीत्, किन्तु तस्य वाक्पटुता तादृशी आसीत् यत् तस्य विषये कोऽपि स्वप्नः अपि न द्रष्टुं शक्नोति स्म। सः व्यापारी आसीत्। गत 40 वर्षाणि यावत् ग्रामे औषधविक्रयणं कुर्वन् वैद्यः वस्तुतः वैद्यः नासीत्। सर्वाणि नकलीवस्तूनि विक्रीय धनिकः अभवत् इति ज्ञात्वा भवतः कथं भवति? यदा एषः मलिनः असत्यव्यापारः प्रकाशितः भविष्यति तदा जगतः जनाः कथं अनुभविष्यन्ति? एते गुरुमौलवीयः सर्वधर्मस्य पुरोहिताः च क्रुद्धाः भविष्यन्ति। परन्तु प्रश्नः अपि अस्ति यत् गोरखव्यापारस्य एतस्य समग्रस्य उजागरस्य अनन्तरं के भवन्तः जनाः तस्य नकलीवैद्यस्य औषधानि सेवनं त्यक्ष्यन्ति वा? सः व्यापारी प्रोफेसरः स्वपदात् निष्कासितः भविष्यति वा? एषः निर्णयः भवतः निर्णयः अस्ति। यदि एतादृशानां विशालानां, प्रसिद्धानां, धनिकानां, धार्मिकवेषधारिणां च जनानां प्रकाशनं भविष्यति तर्हि भूकम्पात् पूर्वमपि जन्मनसि भूकम्पः भविष्यति। अथ एव अहं गत 36 वर्षेषु मम मुखं न उद्घाटितवान्। यदा यदा अहं कस्यचित् गृहं गच्छामि स्म तदा सः स्वस्य गुरुस्य फोटो दर्शयति स्म। तस्य बहु प्रशंसा च करोति स्म। अहं च मौनेन शिरः न्यस्य मम सहमतिम् अभिव्यञ्जयन् दूरं गच्छामि स्म। यतो हि अनृतलोके अनृतेन सह सम्मतिः श्रेयस्करम्। अत्र सर्वंशो अस्ति। एते सर्वे धार्मिकवेषधारिणः परिभ्रमन्तः बहिः एकं वस्तु अन्तः किञ्चित् अन्यत्। ते केवलं स्तुति रोचन्ते। तान् बहु प्रशंसन्तु। यदि भवन्तः तेषां असत्यं सहमताः तर्हि ते सुखिनः तिष्ठन्ति। ईश्वरं न जानन्ति मूर्खाः इत्यादयः कदापि न वदन्तु। -2
यदि भवता सत्यं वक्तव्यं तर्हि केवलं यावत् ते पचन्ति सर्षपस्य समं, यदि च तदपि न वदसि तर्हि भवतः मैत्री सुष्ठु तिष्ठति। अत्र नियमाः किञ्चित् एतादृशाः सन्ति। इदानीं भवतः मनसि एकः प्रश्नः आगच्छेत् यत् अहं किमर्थम् एतादृशान् बृहत् शक्तिशालिनः धर्मगुरुणा प्रकाशनं कर्तुं प्रयत्मानोऽस्मि। उत्तरम् आम्, भवतः प्रश्नः सम्यक् अस्ति। यतः यदि अहं भवन्तं स्पष्टतया न वदामि तर्हि भवन्तः तेषां अनुयायी भूत्वा महती हानिम् अनुभविष्यन्ति इति न ज्ञास्यन्ति। त्वम् आत्मानं नाश्यसि। त्वं मात्रं त्यक्तुं सज्जः असि। भवता अपि सर्वाणि वस्तूनि सङ्गृहीतानि। परन्तु एषः मम सन्देशः नास्ति, अपितु भवतः ईश्वरस्य सन्देशः यत् भवतः मात्रं त्यक्त्वा महत् अपराधः अस्ति। अस्य अपराधस्य परिणामः भवद्भ्यः वर्षसहस्रद्वयं कारागारे स्थित्वा दातव्यं भविष्यति, यस्य विषये भवतः सूचना नास्ति। शेषं सर्वं मया भिडियाभिः पुस्तकैः च कथितं, किन्तु 2000 कारावासस्य विषये एतत् न कथितम्। यदा समयः आगच्छति तदा अहं भवद्भ्यः अपि वक्ष्यामि, यस्य कृते अहं भवन्तं प्रतिज्ञामि। भवतः प्रत्येकस्य प्रश्नस्य उत्तरं दातुं प्रतिज्ञामि, यद्यपि भवन्तः विनयशीलः जिज्ञासुः इति पृच्छन्ति, न तु अभिमानी इति। क्षीरं क्षीरं जलं च परिमयित्वा पुरतः स्थापयिष्यामि। च भवन्तं प्रार्थयिष्यामि यत् मात्रं त्यक्त्वा कदापि दुष्टं न कुर्वन्तु। मया भवन्तं स्पष्टतया वक्तव्यं यत् भवन्तः स्वस्य अपि च मातापितॄणां हिताय चिन्तनीयाः। किमर्थं त्वं मात्रं त्यक्तुं सज्जः असि? न कश्चित् माता इच्छति यत् तस्याः पोषितः बालकः वृद्धः भूत्वा ता त्यक्त्वा विनाशकारी समूहे सम्मिलितः भवेत्। न कश्चित् पिता इच्छति यत् तस्य पालितः बालकः स्वपितरम् उपेक्ष्य तं त्यक्त्वा विनाशमार्गं गच्छेत्। यदि भवान् बालस्य मातापिता अस्ति तर्हि भवान् एतत् सम्यक् अवगन्तुं शक्नोति। एतेषां भ्रष्टधर्मप्रचारकाणां विषये सत्यं न कथयित्वा एषा माता भवन्तं सहस्रवारं प्रमाणानि च दत्त्वा बहुवारं प्रार्थितवती यत् एतां त्यक्त्वा एतां त्रुटिं मा कुरुत् इति। मा त्यजतु। यदि त्वं तत् त्यजसि तर्हि त्वं बहु दुःखं प्राप्स्यसि। मम वर्षपुराणेषु पुस्तकेषु वीडियोषु च भवन्तः एतत् अनुरोधं द्रष्टुं शक्नुवन्ति। यदि भवान् एतानि पुस्तकानि वीडियो च अन्तर्जालस्य मध्ये न प्राप्नोति तर्हि मा सूचयतु, अहं तानि भवद्भ्यः उपलब्धं करिष्यामि। यस्मिन् भवन्तः स्पष्टतया पश्यन्ति यत् वर्षाणि यावत् माता रोदिति स्म, मा त्यजन्तु इति वदति स्म। परन्तु भवन्तः एतेषु धर्मेषु धार्मिक गुरुवचनेषु च प्रवृत्ताः भूत्वा आत्मनः नाशं कर्तुं प्रवृत्ताः सन्ति। अतएव इदानीं मया भवद्भ्यः स्पष्टतया वक्तव्यं यत् यदि भवन्तः एतेषां जनानां अनुयायी भवन्ति तर्हि भवन्तः स्वमातुः विरक्ताः भविष्यन्ति, तथा च यदि भवन्तः स्वमातुः विरक्ताः भवन्ति तर्हि तेन भवतः किमपि हितं न भविष्यति। भवतः अपि न प्राप्स्यति मोक्षं, न स्वर्गं च न वैकुण्ठं देवलोकं वा। भवता तत् दुःखं च गन्तव्यं यत् भवन्तः कल्पयितुं अपि न शक्नुवन्ति। यतः मात्रं न श्रुत्वा ता त्यक्त्वा विनाशकारी निर्णयः। भाग 11। अस्मिन् मृत्तिकायां कर्मबीजानि रोप मया अस्मिन् गत 36 वर्षेषु लक्षकोटिः व्ययिताः। बहवः जनाः चिन्तयन्ति स्यात् यत् अहं किमर्थं दिवारात्रौ एतावत् परिश्रमं करोमि, एतस्मिन् किमर्थम् एतावत् धनं व्ययामि, किमर्थम् एतावत् धनं समयं च अपव्ययितव्यं यत् गत 36 वर्षेषु एकः अपि व्यक्तिः अवगन्तुं न शक्तवान्। यतो हि अहं जानामि यत् अस्मिन् मृत्तिकायां यत् रोप्यते तत् कुत्रापि न गच्छति। सत्यं परमं माता परमा अस्ति। मातुः कृते कियत् अपि करोषि तस्याः कृपा कोऽपि प्रतिदातुं न शक्नोति। अस्याः मातुः मम असङ्ख्याताः आशीर्वादाः सन्ति। अन्ये बहवः जनाः एतस्याः मातुः सेवा कुर्वन्ति, परन्तु ते ता अद्यापि ज्ञातुं न शक्तवन्तः। तेषां लघुचित्ताः न अवगन्तुं शक्नुवन्ति यत् प्लूटोग्रहस्य माता तान् कथं अत्र आनेतुं इतः स्वर्गं प्रति नेतुं शक्नोति। अपि च यदि सर्वे धर्मनायकाः शीघ्रं धनं प्राप्तुम् इच्छन्ति तर्हि तेषां मायाजाले फसन्ति।
अतएव अनेके जनाः धार्मिकस्थानानां निर्माणार्थं कोटिरूप्यकाणि दानं कृतवन्तः, परन्तु तेभ्यः किमपि परिणामं न प्राप्नुयुः। यतो हि मूर्खता समर्थनेन सत्फलं न भवति। यदि ते तत् धनम् अस्मिन् मृत्तिकायां रोपितवन्तः स्यात् तर्हि एषा माता तेभ्यः सुन्दराणि फलानि ददाति स्म। सा एव माता कस्मात् अपि न खादति, किन्तु यदि बीजं वपसि तर्हि अनन्तफलवृक्षं ददाति। यदि भवन्तः सम्यक् बीजं यथासमये सम्यक् स्थाने रोपयन्ति तर्हि एषा माता कल्याणं करिष्यति। तत्पि वदामि, यदि त्वं मात्रं न जानासि तर्हि लोभात्मा सेवस्व। सद्यः लोभी परिचिनोति, लोभी अपि भविष्यस्य मार्गे गन्तुं न शक्नोति। भवन्तः अवश्यं दृष्टवन्तः यत् सुन्दराः फलवृक्षाः अपि तूफानैः नष्टाः भवन्ति, अथ अत्यन्तं विनयेन तेषां सेवां कुर्वन्तु। त्रुटितः अपि त्रुटिं न कर्तुं प्रयत्सो। अहं बहु सामान्यः पुरुषः अस्मि। यदि पश्यामः तर्हि भवतः मम च विशेषः भेदः नास्ति। वयं सर्वे एकस्यैव मानवलोकस्य, एकस्यामेव पृथिव्याः, एकस्यामेव मानसिकतायाः जनाः स्मः। भविष्ये वयं सर्वे इतः भिन्नदिशि गमिष्यामः। यः माता मां स्वेन सह नेष्यति वा अत्र त्यक्ष्यति वा इति अपि न जानामि। यः माता मां राजानं करिष्यति वा याचकम् इति न जानामि। परन्तु अहं बहु परिश्रमं करोमि। दिवारात्रौ परिश्रमं करोमि, येन अहं किमपि त्रुटिं न करोमि। तथापि तस्य त्रुटयः कोऽपि न अवगच्छति इति कारणतः त्रुटयः अवश्यं कृताः। परन्तु त्रुटयः न कर्तुं प्रयत्नस्य संगमेन अहम् अपि प्रार्थना कुर्वन् अस्मि। यतः अहं जानामि एषा माता च पिता च यथा दयालुः समः कठोरः क्रूरः च। तत्तिरिक्तः अहं जानामि यत् ते कदापि गलत न्यायं न कुर्वन्ति, अथ अहं तान् बहु प्रार्थयामि। यदा अहं तं प्रार्थयामि तदा अहं बहु अभिभूतः भूत्वा अक्षरशः तस्य पादयोः पत्ति। यतः अद्यापि बहु किमपि अवशिष्टम् अस्ति। यदा एषा माता अमावास्यां जनयति तदा तस्याः दोहखण् यथा मातुः नवसन्ततिं जनयति। चलिष्यति। तत्र निःश्वासः भविष्यति। विशालस्य भूकम्पस्य कारणेन जनाः परितः कम्पिताः भविष्यन्ति, ते स्वगृहात् बहिः आगत्य विचलिताः भवितुम् अर्हन्ति। परन्तु बालकं जनयित्वा मातुः जीवनं परिवर्तते। यदि तस्य जीवनं परिवर्तते तर्हि तस्य अङ्के उपविष्टानां सर्वेषां बालकानां जीवनमपि परिवर्तते। अहं बहु विनयेन स्पष्टं कर्तुम् इच्छामि यत् जगति प्रायः 10,000 सम्प्रदायाः सन्ति, तेषु प्रत्येकस्मिन् सम्प्रदायेषु कश्चन उत्तराधिकारी वा अन्यः वा अस्ति। अपि च प्रायः 100 गुरुवः सन्ति ये अपारधनेन धन्याः सन्ति। तेषु सर्वेषु अहमेव तादृशः धार्मिक गुरुवः यस्मै ईश्वरः एतत् सनातनं सत्यं दत्तवान्, यः भविष्ये घटितस्य एतस्य घटनायाः विषये जानाति, यः ईश्वरेण सह वार्तालापं कृतवान्, यः ईश्वरस्य मातुः विषये च जानाति, अथ एव मम वचनं शृणोति, सः स्वमात्रं परिचिनुष्यति। मम विहाय सर्वेषां धर्माणां धर्मगुरुवः सन्ति, यः तेषु विश्वासं करोति सः पृष्ठतः अवशिष्यते, यतो हि मम विहाय अन्यः कोऽपि धर्मगुरुवः न जानाति यत् एषा माता अस्मान् कुतः आनयति, कुत्र च अस्मान् नयति इति। अत्यन्तं विनयेन एतत् स्पष्टीकरोमि यथा भवतः कृते सर्वं स्पष्टं भवति। भाग 12 किं कर्तव्यम्? एषा माता त्वां सत्कार्यं कर्तुं प्रस्वम् अकरोत्। सत्कार्यं कर्तुं भवान् सत्पुरुषः भवितुम् अर्हति। सत्पुरुषः भवितुं भवता स्वस्य DNA सम्पादनं कर्तव्यम्। सत्या सूचना DNA मध्ये पूर्णीया भवति। यतः कोऽपि मनुष्यः यावत् तस्य DNA सत्यसूचनाभिः पूरितः न भवति तावत् सत्पुरुषः भवितुं न शक्नोति। अतएव अहं वदामि यत् सद्यः मिथ्यासूचनाः मेटित्वा सत्यसूचनाभिः पूरयन्तु। अस्याः मातुः ऋणसहस्रं भवतः अस्ति, यत् भवतः परिशोधनार्थं न्यूनः समयः अस्ति। अस्य अवसरस्य शीघ्रं लाभं गृहीत्वा तस्य सेवा कुर्वन्तु। अस्याः मातुः विषये जनान् कथयतु। गृहात् अनृतस्य मलम् अपसारयतु। स्वच्छं कुरुतु। स्वगृहस्य वातावरणं सत्येन पूरयतु। अयं प्राप्तः महेश शास्त्री इत्यस्मै गुरुत्वेन स्वीकृत्य सर्वेभ्यः तस्य विषये कथयन्तु इति गर्वम् अनुभवन्तु।
एत्योः प्रसिद्धयोः गुरुयोः मा मूर्खः भवतु। जनसमूह त्यजतु। हिंसाद्वेष प्रसारकाः ग्रन्थाः अज्ञानिनः त्यजन्तु। सत्यग्रहण मात्रेण भवतः चिन्तन पद्धतिः परिवर्तते। अस्याः पृथिव्याः सत्यस्य, दयालुस्य, दानशीलस्य, निष्ठायाः, अधर्मस्य, अज्ञानस्य च नाशकस्य आवश्यकता वर्तते। अत्र ज्ञानस्य आवश्यकता, शान्तिः आवश्यकः, सुखस्य आवश्यकता, शिक्षा आवश्यकः, स्वच्छतायाः आवश्यकता, सत्यस्य आवश्यकता अस्ति। अतएव प्रथम स्वयं सत्यं स्वीकृत्य ततः प्रियजनानाम् अपि उपदिष्टु। पृथिव्यां ये समस्याः सन्ति तेषां अर्धं शैतानेन लिखितानां शास्त्राणां कारणम् अस्ति। एतेषां पुस्तकानां पूर्णतया नाशार्थं योगदानं कुर्वन्तु। यतः एतेषां राक्षसानां कारणात् सज्जनाः अतीव व्याकुलाः भवन्ति। मातुः कृते भद्रं पितुः कृते च भद्रं भव। यतो न कश्चित् एत्योः महत्तरः। एत्योः कारणात् एव त्वं विद्यते। उभौ जीवितौ अतएव त्वं जीवसि। जीवने यत्किमपि हितं प्राप्तं, एषा एव माता भवन्तं सर्वं दत्तवती। केवलं चिन्तयतु यत् कोटियः सद्विषयाणि भवद्भ्यः एषा माता दत्तवती, अद्य च एषा माता वदति सः भवद्भ्यः अधिकं सुन्दराणि वस्तूनि दास्यति इति। अतएव विश्वासः। यदि त्वं मातुः विश्वासं करोषि तर्हि त्वं सर्वदा सुरक्षितः भविष्यसि। मात्रं कदापि न त्यजतु। तत् त्यक्त्वा अन्तरिक्षं मा गच्छतु। मातुः प्रति कदापि कृतघ्नः न भवतु। मातुः समीपं कदापि न शिकायतु। एतत् सर्वं अन्तर्धानः भविष्यति, पुनः उत्पद्येत् च। यतः सर्वनाशं विना दुष्टस्य नाशः न भवति। अस्मिन् मम्मते विश्वासं कुरुत यत् सा यत् किमपि करोति तत् सर्वोत्तमम्। त्वं द्वारस्य समीपे असि। भवता केवलं सत्यस्य भित्ति लङ्घितव्यम्। ता भित्ति लङ्घयतु भवतः जीनेषु सत्यस्य मूल्यानि भवितुमर्हन्ति। एतत् अवसरं मा त्यजन्तु। किमपि त्रुटिं मा कुरुत। मया दृष्टं यत् यदा अहम् एतानि सर्वाणि वचनानि बहुभ्यः सज्जनेभ्यः कथयामि तदापि ते किं कर्तव्यमिति न अवगच्छन्ति। बहवः जनाः चिन्तयन्ति यत् कदाचित् अहं तेभ्यः किञ्चित् मन्त्रं दास्यामि यस्य जपेन तेषां हितं भविष्यति, अथवा किञ्चित् चमत्कारिकं ग्रन्थं पठितुं प्रार्थयिष्यामि यत् तेषां लम्बितकार्यं सम्पन्नं कर्तुं साहाय्यं करिष्यति। अथवा अहं कस्मिंश्चित् धार्मिकस्थाने गत्वा क्षुधार्तस्य पुरुषस्य भोजनं कर्तुं प्रार्थयिष्यामि येन तस्य दुष्कर्म इत्यादिषु सुधारः भविष्यति। दो भवतः सर्वं कार्यं सुष्ठु भविष्यति, परन्तु भवतः गलत मार्गं त्यक्त्वा सम्यक् मार्गं अनुसृत्य एतत् कर्तव्यं भविष्यति उत्तमं कार्यम्। अस्य सत्कार्यस्य कृते आर्थिकरूपेण योगदानं कुर्वन्तु। यदि भवान् आर्थिकरूपेण योगदानं दातुं न शक्नोति तर्हि एतां शाश्वत सत्यवार्ता सम्यक् ज्ञातव्यम्। प्रश्न की कर्तव्यम्? उत्तरम् आर्थिक योगदानं करणीयम्। प्रश्न कुत्र दातव्यम्? उत्तर शिव आश्रम पंजीकृत संस्था के सदस्य बने। प्रश्न यदि आर्थिक रूपेण योगदानं दातुं क्षमता नास्ति तर्हि किम्? उत्तरं तर्हि एतत् रहस्यं ज्ञातव्यम्। शिक्षमाण मात्रं सफलो भविष्यसि। तथापि अहं वदामि यत् कृपया आर्थिक सहायता कुर्वन्तु। यतः यदा भवन्तः अस्याः मातुः कृते किमपि योगदानं दत्ति तदा एव भवतः विषये विश्वासः जागरिष्यति, भवतः मातुः समीपं भवितुं शक्नोति। भवन्तः यथा यथा योगदानं दत्ति तथा तथा मातुः समीपं गमिष्यन्ति। अस्मिन् जगति मुक्तं किमपि नास्ति। प्रश्न कथं? उत्तरम् एकदा भवन्तः प्रबुद्धाः भवन्ति तदा भवन्तः भविष्ये कि भविष्यति, कः मार्गः चिन्वितव्यः इति विषये भवतः समीपस्थेभ्यः दशभ्यः अपि जनानां कृते वार्ताम् अवदति। भवन्तः बहुजनानाम् उपकारं कुर्वन्ति ये। एतदतिरिक्तं भवन्तः स्वमातुः कृते अन्ये बहवः सत्कार्यं कर्तुं शक्नुवन्ति। यथा एक यदि भवान् कस्यचित् महाविद्यालयस्य शिक्षाविभागस्य वा नेतारं जानाति तर्हि विज्ञानस्य पाठ्यपुस्तकेषु पाठ्यमानम् असत्यं सम्यक् कर्तुं वदतु।
वैज्ञानिकान् कथयतु यत् भवता अतीव उत्तम कार्यं कृतं, परन्तु यदा भवन्तः चन्द्रस्य, पृथिव्याः, ब्रह्माण्डस्य च उत्पत्त्यः इत्यादिषु विषयेषु वदन्ति तदा अतीव मूर्खः उन्मत्तः इव वदति। इदानीं एतत् ज्ञात्वा जनसामान्यं प्रति पाठयितुं महान् अवसरः अस्ति। 2. यदि भवान् कस्यचित् धर्मस्य नेतारं जानाति तर्हि भवान् तस्मै वक्तुं शक्नोति यत् सः धार्मिकग्रन्थानां स्थाने एतत् सत्यपुस्तकं पठतु येषु 90% दोषाः सन्ति। एतेन जनानां मनः स्वच्छः भविष्यति, जीवनम् अपि उत्तमः भविष्यति। तथापि महता भूकम्पेन सह सर्वधर्मस्य सर्वाणि शास्त्राणि भस्मरूपेण दह्यन्ते यतः पृथिवी 88 फ़ारेनहाइट स्थानं प्राप्नुयात्। 3. यदि भवान् ISS, इंटरनेशनल स्पेस स्टेशन इत्यादीन् वैज्ञानिक नेतॄन् जानाति तर्हि तान् वदतु यत् एतेषु अरबों डॉलरन् व्ययित्वा ते आकाशे न अपितु भूमौ अधः गृहाणि निर्मातव्याः। देशे बहवः जनाः निराश्रयाः सन्ति। समस्याः उपरि आकाशे न अपितु अधः भूमौ सन्ति। अत्र मानवतायाः आवश्यकता वर्तते। 4. यदि भवान् संयुक्त राष्ट्रसङ्घस्य कञ्चित् नेतारं जानाति तर्हि तस्मै कथयतु यत् एषा एव शिक्षा जगति शान्ति आनेतुं शक्नोति, अथ युद्धे व्ययधनेन गलतशिक्षायाः सर्वथा समाप्तिः भवेत्। यावद् अशुभं भवति तावत् लोके शान्तिः न भवितुमर्हति। ज्ञानद्वारा एव तस्य उन्मूलनं कर्तुं शक्यते, अथ ज्ञानं पाठयन्तु। पृथिव्याः भविष्यस्य योजनानां वार्ता शीघ्रमेव जगति ददातु। 5. यदि भवान् कञ्चित् मुन् धर्मगुरु जानाति तर्हि तस्मै कथयतु यत् कुन् स्वजनस्य मस्तिष्कं प्रक्षाल्य अत्यन्तं दुःखी अपमानितं च कृतवान्। ते पशुरूपेण न्यूनीकृताः। अस्मिन् पुस्तके तेषां स्त्रियाः उपरि गम्भीराः अत्याचाराः कृताः सन्ति। 6. न अपितु 21वे शतके जीवन्तु, असत्यं त्यक्त्वा सत्यं शिक्षन्तु, सुजीवनं च जीवन्तु। 6. यदि भवान् कस्यचित् धर्मस्य नेतारं जानाति तर्हि तस्मै कथयतु यत् विनोदस्य मनोरञ्जनस्य च समयः गतः, अधुना वास्तविकता ज्ञात्वा स्वजनं शिक्षयतु। स्वस्य आर्थिकलाभार्थं अज्ञानस्य समर्थनं मा कुरु। पृथिव्यां प्रत्येकस्य कुटुम्बस्य प्रत्येकस्य सदस्यस्य जीवने यत् आवश्यकं तत् धर्मं न अपितु मानवता एव। 9. 7. भवन्तः संयुक्तराष्ट्रसङ्घस्य शक्तिशालिनः सर्वकारान् बृहत् नेतृभ्यः च वदन्ति यत् पृथिव्यां सर्वेषां धार्मिकग्रन्थानां प्रतिबन्धं कुर्वन्तु, तथा च मानवतायाः धर्मस्य विषये पृथिव्याः मातुः वास्तविकतायाः विषये च अस्मात् पुस्तकात् ज्ञात्वा प्रकृतेः नियमानाम् अनुसरणं कुर्वन्तु। सम्यक् कार्यं कुरु, येन देशे विश्वे च समृद्धिः भविष्यति। 8. भवान् स्वमित्रान् वक्तुं शक्नोति यत् ते सत्यं वार्ताम् अवगन्तुं शक्नुवन्ति, तथा च प्रत्येकस्य गृहस्य प्रत्येकं सदस्यं पृथिवीमातुः भविष्यस्य योजना ज्ञातुम् अर्हति, येन प्रत्येकस्मिन् परिवारे शान्तिः सुखं च भवति। युद्धं त्यक्त्वा आदर्शमानवस्य जीवनं जीवतु। मनसि सत्यं भव वाक्यं नियन्त्रय च। आदर्श जीवन जीवन्तु, केवलं मातापितरौ आज्ञापालनं कुर्वन्तु। 9. परिचितेभ्यः कथयतु यत् विनोदार्थं बहुकालः अवशिष्टः नास्ति। यदि महान् भूकम्पः भवति तर्हि समयमार्गं गताः जनाः रक्षिताः भविष्यन्ति, अशुभमार्गवर्तिनः सर्वे नष्टाः भविष्यन्ति, अथ सम्यक् विषये ज्ञात्वा तत्क्षणमेव सम्यक्मार्गम् अनुसरणं कुर्वन्तु। 10. यदि भवान् पोप इव कञ्चित् महान् गुरुं जानाति तर्हि तान् वदतु यत् तेषां कृते एतादृशी महती त्रुटिः किमर्थं, तर्हि यदि ते ज्ञातुम् इच्छन्ति यत् का त्रुटिः अभवत् तर्हि अहं तान् विस्तरेण तेषां दुष्कृतानां विषये आश्चर्यजनकविस्तरेण वक्ष्यामि। 11. यदि भवान् संयुक्तराज्यस्य भूवैज्ञानिक सर्वेक्षणस्य कञ्चित् वरिष्ठनिदेशकं जानाति तर्हि तस्मै कथयतु यत् एतादृशः महत् भूकम्पः भविष्यति, भवान् किमर्थं न सहमतः? त्वं कुत्र सुप्तवान्? किमर्थं जनसामान्यं न कथयसि? भवद्भिः किं जातम्? 12. यदि भवान् कञ्चित् धनिकं जानाति तर्हि तान् वदतु यत् एतस्य धनस्य उपयोगेन जनानां कृते एतस्याः सत्यावार्तायां कथनं कुर्वन्तु, अवसरस्य लाभं च लभन्तु।
यदि भवन्तः यथा समय सम्यक् कार्यं कुर्वन्ति तर्हि धर्मस्य इतिहासे भवतः नाम लिखितं भविष्यति। 13 यदि भवान् कञ्चन अतीव प्रसिद्धः व्यक्ति जानाति तर्हि तस्मै कथयतु यत् जनसमूहः भवतः वचनं शृणोति। भवान् जनसामान्य वदतु यत् एषः विशालः भूकम्पः आगन्तुं प्रवृत्तः अस्ति, अथ इदानीं सम्यक् कार्यं कुरुत्, उत्तमं जीवनं च जीवतु। एषा माता भवतः प्रसिद्धतायाः वास्तविकं फलं दास्यति। यदि भवान् कञ्चित् मीडिया व्यक्ति जानाति तर्हि तान् वदतु यत् भवान् विश्वस्य बृहत्तमं वार्ताम् अपि न दर्शयति। एतत् ज्ञातुं प्रत्येकस्य मानवस्य अत्यन्तम् आवश्यकम् अस्ति। भवान् किं करोति? मानवतायाः कृते उत्तमं, सरलतमं, महत्त्वपूर्णं च कार्यं प्राथमिकताम् अद्दात्। 15 यदि भवान् नासा संस्थायाः कञ्चन निर्देशकं, स्पेस एक्स संस्थायाः एलोन मस्कं वा तादृशं जनं वा जानाति तर्हि तान् वदतु यत् अन्तरिक्षस्य स्थाने अस्याः पृथिवीमातुः विषये जनान् शिक्षयन्तु च। अत्र बहु किमपि घटितुं गच्छति। ततः पूर्वं दारिद्र्यं, क्षुधा, निराश्रयता, बेरोजगारी, निरक्षरता च निवारयित्वा अवशिष्टेषु दिनेषु सर्वे सुखेन जीवन्तु। 16 यदि भवान् जीन्स सम्पादन कम्पन्योः निदेशकं जानाति तर्हि तस्मै कथयतु यत् एषा माता सहस्रवर्षेभ्यः भवतः प्राकृतिक जीन्स सम्पादनं कुर्वती अस्ति। अतएव एतत् कट एंड पेस्ट पद्धति त्यक्त्वा मातुः, पृथिवी, पितुः, कोर, स्वर्गस्य, पुनर्जन्मस्य, एवोल्यूशन विषये ज्ञात्वा मानवतायाः सेवा कुर्वन्तु, तदा भवतः जीनाः स्वयमेव सम्पादिताः भविष्यन्ति। 17 समग्रतया विश्वस्य जनान् वदन्तु यत् बहुकालः अवशिष्टः नास्ति, अथ दिवसान् सम्यक् व्यतीतयन्तु। मा युद्धं कुरु, सुखी भव। घण्टाभ्यः यावत् नीरसकार्यक्रमाः पश्यतु, स्थाने पृथिवीमातुः रहस्यं ज्ञातव्यम्। मज्जन्तु किन्तु मुख्यकार्यं प्राधान्यं ददातु। मुख्यकार्यस्य अर्थः पृथिव्याः भविष्यस्य योजना, अतीतस्य भविष्यस्य च मार्गस्य रहस्यं ज्ञात्वा भविष्यस्य मार्गे गमन्। मातुः सह वसन्। 18 अत्र च कोऽपि सिद्धः नास्ति इति अपि ज्ञातव्यम्। मातृपितृव्यतिरिक्तो तौ मातृपितृरूपत्वात्। अत्र विश्रामं कुरुत् न वैद्याः, न न्यायाधीशाः, न धर्मगुरुः, व्यापारिणः, शिक्षकाः, वैज्ञानिकाः, राजनेतारः, पतियः, पत्न्यः, मित्राणि, सहचराः इत्यादयः सिद्धाः सन्ति। न कश्चित् अत्र सिद्धः भवितुम् अर्हति, यतः तृतीयग्रहमार्गः सिद्धिमार्गः न तु सिद्धेः। जीवने कुत्रचित् वञ्चितः अपि तस्य विषये कस्यचित् दोषं मा ददातु, तस्मात् शिक्षन्तु च। यत्त्वम् आत्मा एव नासि यावत् त्वम् अत्र तिष्ठसि तावत् त्वम् एते कटुअनुभवाः प्राप्स्यसि। अथ यदि भवन्तः एतत् कटुम् अनुभवन् न इच्छन्ति तर्हि भविष्यं प्रति गच्छन्तु। एतामात्रं मुहुर्मुहुः अभिवादनं कुर्वन्तु। भोजनं कुर्वन् भवतः मुखस्य अन्तः स्थापितस्य प्रत्येकं भोजनस्य प्रत्येकं खण्डं भवतः माता कथं सज्जीकृतवती इति स्तुवन्तु। एवं 24 घण्टाः सर्वस्य कृते अस्याः मातुः धन्यवादं दत्त्वा तस्याः प्रशंसां कुर्वन् एव तिष्ठन्तु। 19 भवतः जीवने एव एतादृशं कार्यं कुरुत् यत् आगमिष्यमाणे पृथिव्यां जनाः भवतः नाम गृहीत्वा भवतः सद्मार्गम् अनुसरणं कर्तुं प्रेरिताः भवन्ति। बहवः जनाः चिन्तयन्ति यत् एषः एव जगतः अन्तः अस्ति वा? उत्तरम् अस्ति आम् न। यतः सूर्यास्तस्य अर्थः न विश्वस्य समाप्तिः। एतत् केवलं युगपरिवर्तनम् एव। ननु सज्जनानां शुभकालारम्भः इति नूतनस्य दिवसस्य आरम्भः। परन्तु ततः पूर्वं भवता एकस्य प्रश्नस्य उत्तरं दातव्यं भविष्यति यत् भवता 36 वर्षाणि यावत् किमर्थं मम वचनं न श्रुतम्? कुत्र मया त्रुटिः कृता, कुच एषा स्त्रियाः त्रुटिः कृता? एते धर्मग्रन्थाः वदन्ति यत् मृत्योः अनन्तरं न्यायः अस्ति, परन्तु भवन्तः स्वयमेव वदन्ति यत् मृत्योः अनन्तरं केन दृष्टम्? अतएव एषः निर्णयः जीविते एव करणीयः येन सच्चा इतिहासः निर्मातुं शक्यते। मया अपि सिद्धं कर्तव्यं यत् ईश्वरः स्वर्गात् आगच्छति, तथा च मया अपि सिद्धं कर्तव्यं यत् ईश्वरः आसीत्, ईश्वरः अस्ति, तिष्ठति च।